सूर्यो मा देवो देवेभ्यः पातु वायुरन्तरिक्षाद्यजमानोऽग्निर्मा पातु चक्षुषः चक्षसो विश्वदर्शनयेतेभिः स्वमनामभिर्विधेमतेभिः स्वमनामभिर्विधेमते अहम् परस्तादहमवस्तादहम् ज्योतिषावितमो ववार यदन्तरिक्षम् तदु मे पिता भूदहगुम् सूर्यमुभयतो ददृशाहम् भूयासमुत्तमः समानानामासमुद्रादान्तरिक्षा प्रजापतिर्दधिञ्चावजातेन्द्रप्रश्नौ तु मरुतो वर्षयन्तोऽन्नम् भयपृथिवीम् भिन्धेरम् दिव्यम् नभः रुद्रो दिव्यश्च नो देहीशा नो विसृजादृतिम् पशवो वारेते यदादित्यगेष रुद्रोषधे प्राशाग्नावादित्यम् जहोति रुद्रादेव पशूनन्तर्दधात्ति सोपोषधे स्वेव पशून् प्रतिष्ठापयति कविर्यज्ञस्य वितनोऽधिपन्था नागस्य पृष्ठे अधिलोचने दिवः येन हव्यम् वहति जाति दूत इतः प्रदेता अमुतः सनीरान् यास्ते विश्वास्तमिधस्तन्त्यज्ञेया पृथिव्याम् बर्हिषितोर्येयाः तास्ते गच्छन्त्वाहुतिम् घृतस्य देवा यते यजमानायशर्म आशासानस्तुवीर्यगम् राजस्पोषग्रस्वश्विजम् बृहस्पतिना राजा स्वगातुतो मह्यम् यजमानाय तिष्ठा सन्त्वानक्याभिपरता घृतेन सन्त्वानक्याम्यपवोषधीभिः सन्त्वानक्यामिप्रजगाहमद्यसादीः क्षिदासनभो वाजमस्मे प्रयतु ब्रह्मणस्पत्नी वेदिम् वर्णेन सीदतु अथाहमनुकामिने स्वे लोके विशायिष ुपत्नेरुपसेदिम अग्नेदपत्तदम्भनमदभ्यासो अदाभ्याम् इमम् विश्यामि वरुणस्य वा संयमबद्धेत सविता सुकेतः धातुश्च यो नौ तु कृतस्य लोके स्योनम् मे सह पत्या करोमि प्रेक्षुदे स्थिरस्य वामीरम् भग्निस्य ब्रह्मयत्पदितिर्मध्यम् ददतागम् रुद्रापदृष्टादियुवानामामाहिगम् से वसुभ्यो रुद्रेभ्यादित्येभ्यो विश्वेभ्यो वो देवेभ्यः पन्नेजनेर्गृह्णामि यज्ञाजवः पन्नेजने साधयामि विश्वस्य विश्वावतो वृष्टिजावतस्तवाग्ने वामीरनुसन्दृशि विश्वाहेतागम् देवानि देवे देवेभ्यो यज्ञमधिरन्नस्मिन् सम्मदेजमान आधिरः स्वाहा कृताः समुद्रेष्ठा गन्धर्वमातिष्ठतानो वादस्य पद्मम् निरलीलिताः अषट्कालो वेगायत्रिरेशिरोच्छिनत्तस्तेन सः परापतत्स पृथिवीम् प्राविशत्सखतिराभवद्यस्य खातिरस्तृवा भवति छन्दसामेव सेनावद्यति सरसा अस्याहुतयो भवन्ति तदीरस्यामितो दिवितो मासेत्तङ्गायत्र्याः रक्तस्य पर्णमच्छिद्यपर्णस्य पर्णत्वम् यस्य पर्णमयेजुहोद्भवति सहोम्यास्याहुतयो भवन्ति देवा आहुदे देवा वै ब्रह्मन्न वदन्तपर्णमुपासण शुश्रपावेनामयस्य पर्णमलीजुहोद्भवति न पापग्रश्लोकम् शृणोति ब्रह्म वै पर्णाविण्मरुतोऽन्नम् विण्मारुतो स्वत्थोरस्य पर्णमलीजुहोद्भवत्याश्वत्यपवृद्ब्रह्मणैवान्नमवरुन्धेथो ब्रह्मैव विश्वद्योहति राष्ट्रम् वै पर्णोविदस्वत्थोरत्पन्न जुहोद्भवत्याश्वत्यपवृद्राष्ट्रमेव विश्यद्योहति प्रजापतिर्वाजुहोत्सायत्राहुदि प्रत्यतिष्ठत्ततो विकङ्कतमुदतिष्ठत्ततः प्रजा असृजलयस्य वैकङ्कति ध्रुवा भवति प्रत्येवास्याहुदयस्तिष्ठन्त्यथो वैव जायतरेतद्वये सृजागुं रूपय्यस्तैव गुं रूपाः सृजो भवन्ति सर्वाण्येवेन गुं रूपाणि पशूनामुपतिष्ठन्ते नास्यापरूपमात्मञ्जायते।
उपजामगृहीतोऽति प्रजापतये त्वा ज्योतिष्मते ज्योतिष्पन्तम् गृह्णामि यक्षायक्षवृधे रातम् देवेभ्यो युक्मेभ्यस्तत्तायुभ्यैन्द्रज्येष्ठेभ्यो वरुणराजभ्यो माताभिभ्यः पर्जन्यात्मभ्यो दिवे त्वान्तरिक्षाय त्वापृथिव्ये त्वापेम् रद्विषतो मनोपतिज्यासतो जह्यभयो नो दातीयति सञ्जहि प्राणाय पादाय त्वा व्यानाय त्वा सदे त्वा सदे त्वाभ्यस्तौषधेभ्यो विश्वेभ्यस्ता भूतेभ्यो इतः प्रजा अर्क्षिद्राजायन्तरस्मै त्वा प्रजापतये भूतावन्ने ज्योतिष्मते ज्योतिष्पन्तम् जहोमि याम् वा अध्वर्यश्च यजमानश्च देवतामन्तरितस्तस्यावृष्टेते प्राजापत्यन्तसि ग्रहम् गृह्णेरा प्रजापतिः सर्वा देवता देवताभ्यदेव निह्नुवाते ज्येष्ठो वा ग्रहाण्यस्यैत गृह्यते ज्येष्ठ्यमेव गच्छति सर्वासाम् वा देवतानागौरूपम् यदेशग्रहो यस्यैत गृह्यते सर्वान्येवेन गौ रूपाणि पशूनामुपतिष्ठन्तमुपजापगृहीतोऽधि प्रजापतये त्वा ज्योतिष्पते ज्योतिष्पन्तम् गृह्णामेत्याह ज्योतिदेवेन समानानाम् करोत्यज्ञभ्यस्तत्तारिभ्यैत्याहैतावतेर्वे देवतास्ताभ्येवेन सर्वाभ्यो गृह्णात्यपेन्द्रद्विषतो मन इत्याह भ्रातुर्व्याभवे प्राणाय त्वा बाणाय त्याह प्राणानेव यजमाने दधाति तस्मै त्वा प्रजापतये भूतावन्ने ज्योतिष्पदे ज्योतिष्पन्दम् जहोमेत्याह प्रजापतिः सर्वा देवताः सर्वाभ्यदेवैनम् देवताभ्यो जहोत्याज्य ग्रहम् गृह्णीयात्तेजस्कामस्य तेजो वाज्यम् तेजस्वेव भवति सोमग्रहम् गृह्णीयात् ब्रह्मवर्चसकामस्य ब्रह्मवर्चसम् वै सोमाः ब्रह्मवर्चस्यैव भवति दधिग्रहम् गृह्णीयात्पशुकामस्योर्वेदध्योर्पशमपूर्जैवास्मानोर्जम् पशोरवरुन्धे त्वेत्रतमपि विरञ्जनन्ति विश्वे द्वर्यते तेऽत्रद्भवन्त्यो माः स्वादो स्वाधीर स्वादुना सुजासमतपूषुमसुमधुनाभियोधि उपजामगृहीतोऽधिः प्रजापतये त्वाष्टम् गृह्णामेषतेजोऽधिः प्रजापतये त्वा प्राणग्रहान् गृह्णात्येतावद्वा अस्ति यावदेतग्रहास्तोपाश्चन्दागुन्ति पृष्ठादिशो यावदेवास्तिरतवरुन्धे ज्येष्ठावारेताम्भणा पुरा पितावक्रम् तस्मात्तेषागुम् सर्वादिशोऽभिजिता अभूमनयस्यैते गृह्यन्ते ज्येष्ठमेव गच्छत्यभिदिशो जयति पञ्च गृह्यन्ते पञ्चदिशः सर्वास्येव दिक्ष्मध्रुवन्ति नवनवगृह्यन्ते नव वै पुरुषे प्राणाः प्राणानेव यजमानेषु दधति प्राणीरे चोदहनीरेण गृह्यन्ते प्राणा वै प्राणग्रहाः प्राणैरेव प्रयन्ति प्राणैरुद्यन्ते समेहम् गृह्यन्ते प्राणा वै प्राणग्रहाः प्राणेभ्यः खलु वा एतत्प्रजायन्ति यद्वामदेव्ययोनेश्चपते दशमेहम् वामदेव्ययोनेश्चपते यद्दशमेहम् गृह्यन्ते प्राणेभ्यदेव तत्प्रजायन्ति प्रदेवम् देव्याधिया भरता जातवेदसम् अव्यानो रक्षतानुषवे अयमुष्यप्रदेवयुर्होता यज्ञाय नीयते रथोरयोरभिवृतो घृणीवाङ्गेतदित्मना अयमग्निर्ष्यत्यमृतादिवजन्मनः सहदश्चित्सहीयाम् देवो देवादवे कृतः हिणायास्त्वापदे भजन्नाभापृथिव्या अधि जातवेदो निधि मह्यग्ने हव्यायमोषवे अग्ने विश्वे विश्वनेकदेवैरोर्णावन्तम् प्रथमस्ति तयोनिम् कुलायिनम् कृतवन्तम् सवित्रे यज्ञन्नरविजमानाय साधु सीतहो तस्त्वौ लोकेति कित्वान् सादया यज्ञगुंसुकृतस्य योनौ
देवाने बृहद्यजमाने योधाः निहोता होदकदनेदक्षः अदलब्धौ व्रतप्रमचर्वशिच्छस्तहस्रम् भरस्वदिजिह्वो अग्निः त्वम् दोतस्त्वमुनः परस्तास्तम्बस्याविडभप्रणेता अग्ने तोकस्य हस्तने तनो नाम प्रयच्छन्तीत्यद्बोधि गोपाः अभित्वा देवसविदरीशानम् वार्याणाम् सदावन्भागमीमहे महेद्याः पृथिवीजन इमै यज्ञम् विवेक्षताम् विभृतान्नाभरीमभिः पावग्ने पुष्करादस्य सर्वादिरमन्थरा मोर्ध्वा विश्वस्य पाशतः तमुत्पादध्यम् गृहः पुत्रगीधे अथर्वणः प्रहणम् पुरन्दरम् तमुत्वा पार्थ्यो वृषा समेधे जस्युहन्तमम् धनञ्जयगुम् रणे रणे उदब्रुवन्तु जन्तममुदग्निर्वृत्रहाजने धनञ्जयो रणे रणे आयगुम् हत्तेन खादिनकुम् शिशिम् जातम् न बिभ्रति विषामग्निगस्मद्भरम् प्रदेवम् देववीतरे भरतावसुवित्तमम् आश्रेयो नौरिषीदतो आजातम् जातवेदति प्रियगुम् शुशीतातिथिम् श्यो नृहपतिम् अग्निनाग्निस्तमिभ्यते कविर्गृहपतिर्युवा हव्यवाज्जुह्वास्यः स्वग्रह्यग्ने अग्निना विप्रो विप्रेण सन् सदा सखा सख्यासमिध्यते तम् मर्जयन्त सुक्रतुम् पुरो यावानमाजिषु स्वेषुक्षयेषु वादिनम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकम् महिमानस्तचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ तृतीयकाण्डः समाप्तः चतुर्थकाण्डः प्रारम्भः ॐ इञ्जालः प्रथमम् मनस्तत्त्वानि सविताधियः अग्निम् ज्योतिर्निचाय्य पृथिव्या अध्याभरत् यमनसा देवान् सुवर्यतोधियादिवम् बृहज्योतिः करिष्यतः सविता प्रसुपादितान् युक्ते न मनसा वयम् देवस्य सविदः सवे स्ववर्गे याशक्तैः युञ्जते मन उदरिञ्जते धियो विप्राविप्रस्य बृहतो विपश्चितः विहोत्रादेव युनाविदे कजिन्मही देवस्य सविदुः परिष्टुतिः देवाम् ब्रह्मपूर्वम् नमोभिर्विश्वकार्यन्ति पथ्ये वसूराः शृण्वन्ति विश्वे अमृतस्य पुत्राले धामानि दिव्यानि तस्थो यस्य प्रजाणमन्मन्यजुर्देवा देवस्य महिमानमर्चतः यः पार्थिवानि सौरजागुंसि देवस्य पितामहित्वना देवतविदः पदुवयज्ञम् पदुवयज्ञपतिम् भगाय दिव्योगन्धर्वः केतपो केतन्नः पुनातु वाचस्पतिर्वाचमद्यस्पदातिनः इमन्ना देवतविदर्यज्ञम् पदुपदे वायुवगुम् सखिविदगुम् सत्राजितगुम्भरजितगुम् सुवर्जितम् पितास्तोमगुम् समर्थय गायत्रेण रथन्तरम् बृहदब्दायत्रवर्तने देवस्य त्वादुविदुः प्रथमेश्विनाद्बाहुभ्याः ओष्णाहस्ताभ्याम् गायत्रेण छन्दसा तदेङ्गिरस्पदभ्रिरसिनारिरसिपृथिव्यास्तदस्तादग्निम्बुरेशमङ्गिरस्पदाभरत्रेष्वेण त्वा छन्दसा तदेङ्गिरस्पद्भ्रिरसिनारिरसित्वया वयम् दधस्थाग्निगुंसके मखनितम् पुरेष्यम् जागतेन त्वा छन्दसा तदेङ्गिरस्पद्धस्त आधायत पिता विभ्रजभ्रयम् हिरण्यने तया ज्योतिरजस्रमिदग्निम् खात्ते नहाभरानुष्टुभेन त्वाच्छन्ददादरेङ्गिरस्वते इमामगर्भ्रम् रचनामृतस्य पूर्वादिविदधेव्या तया देवासुतमापभूवृतस्य नाम शरमानपन्ते प्रतोक्तम् वा जिन्नाद्रभवरिष्ठामनुसम्बतम्
दिविते जन्म परममन्तरिक्षेणाभिपृथिव्यामधियोनिः इन्द्रासागुम्रातभञ्जिममस्मिरियामे वृषण्वसु अग्निम् भरन्तमस्मयम् योगे योगे तमस्तरम् वाजे वाजे हवामहे सखा इन्द्रमूतये प्रतोर्वन्नेह्यभक्रामन्नशस्ते रुद्रस्य गाणवत्याम् मनो भूयेहि उर्वन्तरिक्षमन्विः स्वस्तिगव्योजनभयानि कृण्वन् ओष्णा सयुजा सह पृथिव्या स्वदच्छादग्निम् पुरेष्यमङ्गिरस्पदच्छे यज्ञम् पुरेष्यमङ्गिरस्पदच्छे मोग्निम् पुरेष्यमङ्गिरस्पद्भरिष्या मोग्निम् पुरेष्यमङ्गिरस्पद्भरामः अन्वग्निरुणसामग्रमक्षदम् महानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मेन नुद्या वा पृथिवी आततानाम् आगत्य वाद्यध्वनः सर्वामृधो विधोनुते अग्निगौ सशस्ते महतिरक्षुषानिति कीर्तते आक्रम्य वाजम् पृथिवीमग्निमिच्छरुचात्वम् भौम्या वृत्वाजनो ब्रूहियदक्षणामतम् वयम् योस्ते पृष्ठम् पृथिवी तदस्थमात्मान्तरिक्षम् समुद्रस्ते योनिः विख्यायचक्षुषा त्वमभितिष्ठपतन्यतः उत्क्रामहते सौभगागास्मादास्थानाद्यविनोदावाजिन् वयर्गस्यामतु मतौ पृथिव्याहग्निम् घनिष्यन्त उपस्थे अस्याः पुनर्क्रमे द्रविणादावाद्यर्वागस्वलोकम् सुकृतम् पृथिव्याः तदर्खनेव सुप्रतीकमग्निकम् सुबोलुभाणाधिनाग उत्तमे अपो देवेरुपसृजमधुमतेरयक्ष्मार प्रजाभ्यः तासागस्थानादुज्जिघतामोषधयस्वविप्पराः जिघर्म्यग्निम् मनसा घृतेन प्रदिक्षन्तम् भुवनानि विश्वाः पृथन्तिरश्चावयसा बृहन्तम् विदिष्टमन्नकम् रभतम् विदानम् आत्वादिघर्म्यभजता घृतेन रक्षसा मनसा तद्युषस्व पर्यश्रे स्पृहयद्वर्णो अग्निर्नाभिमृशे तनुपाचलषाणः परिराजपतिः कविरग्निर्हव्यान्यक्रमेत् रथत्रत्राणि दाशुषे परित्वाग्ने पुरम् वयम् विप्रगम् सहस्य धीमहि ऋणर्दन्नम् दिवे दिवे भेत्तारम्भम् गुरावतः त्वमग्नेत्यभिस्तमासु सुक्ष्मनिष्टमभ्यस्तमस्मनस्परि त्वम्बरेभ्यस्तमोषधेभ्यस्तम् नृणाम् नृपते जायते शुचिः देवस्य बाहुभ्याम् पोष्णाहस्ताभ्याम् पृथिव्या सदस्यग्निम् पुरेष्टमङ्गिरस्पत्खनामि ज्योतिष्पन्तम् त्वाग्ने सुप्रतीकमजश्रेण भारुणादेद्यानम् शिवम् प्रजाभ्योऽहिकम् सन्तम् पृथिव्या सदस्यग्निम् पुरेष्टमङ्गिरस्पत्खनामि अपाम् पृष्ठमसि तप्रथापूर्वग्निम् परिश्यरपरामपृष्ठम् वर्धमानम् महाज पुष्करम् दिवो मात्रयावरिणा प्रशस्व शर्मजस्थो वर्मजस्थो अच्छिद्रे बहुले उभे यजस्पदी सम्वसाथाम् भर्तमग्निम् पुरेष्यम् सम्वसाथाकम् सुवर्मिदा समेधे पुरसात्मनाः अग्न्यमन्तर्भरिष्यन्ते ज्योतिष्पन्तमजस्रमिते पुरेष्योऽतिविश्वभराः अथर्वा त्वा प्रथमो निरमन्थदग्ने त्वामग्ने पुष्करादर्य सर्वा निरमन्थदा मूर्धा विश्वस्य बाघतः तमुत्वादद्यङ्गिषः पुत्रनीधे अथर्वणः प्रग्रहणम् पुरन्तरम् तमुत्वा पाच्छो वृषा समेधे दस्युहन्तमम् धनञ्जयगुङ्गणेरणे सीदहोतः स्वौ लोके जित्वान् साधया यज्ञकम् सुकृतस्य योनौः देवायैर्देवालहविजालधास्यज्ञे बृहद्यजमानेव योधाः इहोताहोतृषदने विदानस्त्वे ज्योति दिवागुम् असदत्सुदक्षः अनर्थव्रतप्रपधर्मसिष्ठः सहस्रम् भरस्वरिजिह्वो अग्निः सकंसीदस्व महागुम् असिशोचस्पदे ववीतमः ृषुम्भिध्यसृज प्रशस्तदर्शतम् जनेष्वाहिलेऽन्याग्रे अह्नागौ हितो हितेष्वरुषो वनेषु
दमे दमे सप्तरत्ना तथा नोग्यर्होतारिकसारागिरीयान् सन्ते वायुम् वा दृष्ट्वा दधातो तानादेहृदयम् यद्विनिष्टम् देवानाम् यश्चरति प्राणथेन तस्मै च देवभषणस्तुतुभ्यम् सुजातो ज्योतिषा सहसर्मवरोधमासदः सुवः वाचोऽन्ये विश्वरूपम् संयजस्वपि भावसो उदतिष्ठस्मद्भरा वा नो देव्या कृपा दृशेत भाता बृहतासु शुक्मदिनाग्नेयाधिस्तिभिः ऊर्ध्वभूषणभूतये तिष्ठा देवो रथमिता ऊर्ध्ववाजस्य सनितायन्द्रभिर्वाघद्भिर्विह्वजामहे सजातो गर्भोऽधिरोदस्योरग्ने चारुर्विभजवोषधीषु चित्रश्रिशपरितमागस्यक्तः प्रमातृभ्यो अधिकरिकनद्दाः स्थिरोभवेष्वङ्गाशुद्भववाजर्वन् ऋतुर्भव सुषदस्तुमग्ने पुरेणवाहनः शिवोभव प्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः मार्त्या वा पृथिवी अभिजोषो मान्तरिक्षम् मा वनस्पतेन प्रयितुवादे कणिकृतन्नानसद्रादभः पत्वाः भरण्यम् पुरेश्यम् मा पाद्यायुधः पुरा रासभोभाङ्करिकृतत्सुयुक्तो विषणारथेः स वाग्निम् पुरेश्यमाशुद्धोतो महादिदः पुराग्निम् वृषणम् भरन्नपाङ्गर्भगुन्तमुद्रिरम् अज्ञायाहिवेतरहृतगुम् सत्यम् ओषधप्रतिगृह्णेताग्निमेतगुम् शिवमायन्तमभ्यत्र युष्मान् यस्मिन् विश्वावतेरनातेर्निषेदन्न अपदुर्मतिगुम् हनत् ओटदजप्रतिमोदध्वमेनम् पुष्पावते सुरविपराः अयम् गर्भऋत्विजः प्रत्नगुम् सधस्थमासरत् विपाशिनापुरुषासोऽसिनो बाधस्मद्विजो रक्षसो अमीवाः शर्मणो मृषः शर्मणि स्यामग्नेरहगुम् सुभवस्य प्रणेतौ आपोहिष्ठामयो भुवस्तानभूर्जे तथातन महेर्णानि चक्षसे यो वश्यवतमोरसस्तस्य भाजयते हरः उषतेरिव मातरः तस्मारङ्गमामभोरस्य क्षया यजिन्वथा आपो जनयथा जनः मित्रः सकुंसृज्य पृथिवीम् भूमिम् च ज्योतिषासः सुजातम् जातवेदनमग्निम् वैश्वानरम् विभम् अयक्ष्माय त्वातकम् सृजामि प्रजाभ्यः विश्वेः त्वा देवा वैश्वानराः सकुंसृजन्त्वानुष्टुभेन छन्दधाङ्गिरस्पद रुद्राः संभृत्य पृथिवीम् बृहज्योतिः समीधे तेषाम् भानुरसदिक्षुक्रो देवेषु रोचते सकम् दृष्टाम् वसुभिरुद्रैर्धीरैः कर्मण्याम् मृदम् हस्ताभ्याम् मृद्वेम् कृत्वा श्रीबालीकरोतु ताम् श्रीबालीसुकपर्दासु पुरीरासौ पशा सा तुभ्यमदिते महावोखाम् दधातु हस्तयोः मुखाम् करोति शक्त्या बाहुभ्यामदिर्धिया माता पुत्रैर्यथोपस्थेषाग्निम् विभक्तु गर्भा नखश्च शिरोधिरेज्ञस्य पदे स्थः पथमस्त्वा गृण्वन्तु गायत्रेण छन्ददाङ्गिरस्मत्पृथिव्यति रुद्रास्त्वा गृण्वन्तु त्रैष्टुभेन छन्ददाङ्गिरस्मदन्तरिक्षमस्यादित्यास्त्वा गृण्वन्तु जागतेन छन्ददाङ्गिरस्मद्यौरथि विश्वे त्वा देवा वीरे स्वाणा कृण्वन्त्वानुष्टुभेन छन्ददाङ्गिरस्मद्विशो यद्ध्रुवादि धारणामरि प्रजागुम् राजस्पोषङ्गौ भत्यगुम् सुवेर्यगुम् स जाता ेरास्त्राभिरम् गृह्णातुमान्तेन छन्ददाङ्गिरस्पत् कृत्वा यथामहे मुखाम् मृण्मलेयोनिमग्नये ताम् पुत्रेभ्यः सम्प्रागच्छदिति श्रवयानिति
पथमस्ताधूपयन्तु गायत्रेण छन्ददाङ्गिरस्पद्रुद्रास्ताधूपयन्तु प्रेष्टुभेन छन्ददाङ्गिरस्पदादित्यास्ताधूपयन्तु जागतेन छन्ददाङ्गिरस्पद्विश्वे त्वा देवावेश्वानराधूपयन्तारष्टुभेन छन्ददाङ्गिरस्पदिन्द्रस्त्वाधूपयत्वङ्गिरस्पद्विष्णुस्त्वाधूपयत्वङ्गिरस्पद्वरुणस्त्वाधूपयत्वङ्गिरस्पदिरिष्ट्वा देवे विश्वदे ङ्गिरस्पत्खरत्वमदेवानापत्नीर्देवेर्विश्वदेव्यावदे पृथिव्यास्तदश्चेङ्गिरस्पद्दसुखे त्वादेवेर्विश्वदेव्यावदे पृथिव्यास्तदश्चेङ्गिरस्पदभीन्धदामुखे ग्नास्तादेवेर्विश्वदेव्यावदे पृथिव्यास्तदश्चेङ्गिरस्पच्छभयन्तोखे मरो योजनयस्तादेवेर्विश्वदेव्यावदे पृथिव्यास्तदस्तेऽङ्गिरस्पत्पजन्तोखे मित्रेणामुखाम् पदेषामाभेदि एतान्ते परिदधाम्यभित्यै अभीमाम् महिनादिवम् मित्रो बभूवः प्रधाः उदश्रवसा पृथिवीम् मित्रस्य चर्षणे दशनो देवस्य सारथिम् द्युम्नम् चित्रश्रवस्तमम् देवस्त्वादमितोद्भवदुपाणिस्वम् गुरिः बाहुदसर्प्याः अपद्यमाना पृथिव्याशालापृणा उत्तिष्ठ बृहते भवोद्भातिष्ठध्रुवा त्वम् वसवस्त्वाच्छन्दन्तु गायत्रेण छन्ददाङ्गिरस्पद्रुद्रास्त्वाच्छन्दन्तु त्रैष्ठभेन छन्ददाङ्गिरस्पदादित्या स्वाच्छन्दन्तु जागतेन छन्ददाङ्गिरस्पद्विश्वे त्वा देवा वैश्वानराच्छन्दन्त्वानष्टभेन छन्ददाङ्गिरस्पद् समास्त्वाग्निर्दवो वर्धयन्तु संवत्सरार्षयोगानि सत्या तम् दिव्येण दीतिहिलोचनेन विश्वाभाषि प्रतिश पृथिव्याः सन्तेभ्य स्वाहाग्ने प्रतबोधये नमुच्चतिष्ठ महते सौभगाय माचरिषुर्वसत्ताते अग्ने ब्रह्माणस्ते शरः सन्तुमान्ये त्वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः सपत्रहानो अभिमानयच्छस्वे विवेकाघिक्षप्रयच्छन् इहैवाग्ने अतिसारणार्यम् वा त्वा निक्रन् पूर्वचितो निकारिणः क्षत्रमग्ने सुजममस्तुभ्यमुपसत्तावद्धतान्ते अनिष्ठितः क्षत्रेणाग्ने स्वायुस्व गौरभस्तमित्रेणाग्ने मित्रधेये यतस्व जातानाम् मध्यमस्थाग्ने विहव्यो दीदिहेह अतिनिहो अधिस्थितोत्यजित्यमत्यरादिमग्ने विश्वाज्ञग्ने दुरितादहस्माथास्मभ्यगम् सहवीरागम् रहिन्दाः अनाधिष्यो जातवेदा अनिष्ठितो विराडग्ने क्षत्रभर्दीदिहेह विश्वासा प्रमञ्जन्मानुषेर्भिशिवाभिरद्यपरिपाहिनो वृधे बृहस्पते सवितर्बोधनेन कंसकंसिरञ्जित् सन्तरागंसकंसि साधि वर्धनेनम् महते सौभगाय विश्वदेन मनुमनन्तु देवाः अमन्त्रभोजासगर्जमस्य बृहस्पते अभिशस्तेन मञ्चः प्रत्यौ हतामश्विना मृत्युमस्माद्देवानामग्ने भिषजासजीभिः उद्भयन्तमसस्परि पश्यन्तो ज्योतिरुत्तरम् देवम् देवत्रासोर्गमगन्मज्योतिरुत्तमम् ओर्ध्वास्य तमिथो भवन्तोर्ध्वा सुप्रासोदेकश्यग्नेः युमत्तमा सुप्रतीकस्य सूनोः तनो न पादसुरो विश्ववेदा देवो देवेषु देवः पथानक्तिमध्वा घृतेन मध्वायज्ञम् न क्रते प्रीणानो नराशगुंसो अग्ने सुकृदेवः सविता विश्ववारः अच्छायमे जितवता घृतेने दानो वह्निर्नमसा अग्न्यज्ञसृजो अर्धनेषु प्रयत्सु स यक्षदस्य प्रिमानमग्ने सयि मन्द्रासु प्रयसः पदुश्चे तिष्ठो वधुधातनश्च द्वारो देवीरन्वस्य विश्वे कृतातदन्ते अग्नेः पुरुव्यजसोधान्नापत्यमानाः
ोषणे दिव्येन यो नाभुषा सानक्ताः इमै यज्ञमवतामद्भरन्नः दैव्या होतारावोर्ध्वमद्भरन्नोऽग्नेर्जिह्वामभिगृणीतम् कृतन्नस्विष्टिम् विश्रो देवेर्बलिहिरेदगम् सहन्दिरास्पति भारति महीकृणाना तन्नस्तुरे ममद्भुरम् पुरुक्षत्वष्टा सुवीरम् कायस्कोशम् विश्यतु नाभिमस्मे वनस्पतेव स जागराणस्त्मना देवेषु अग्निर्हव्यगुंसमितासूदयाति अग्ने स्वाहा गणिजादवेन इन्द्राय हव्यम् विश्वे देवा अविरञ्जषन्ताम् हिरण्यगर्भस्त्वमवर्तदाग्रे भूतस्य जातः पथिरेकासीत् सदाधारपथिवेन्द्यामुदेवाङ्कस्मै देवाय हविषा विधेम यः प्राणतो निमिषतो महित्वै गरिद्रा जाजगतो बभूव यदीशे अस्य द्विपदश्च दुष्पदः कस्मै देवाय हविषा विधेम यात्मदा परदा यस्य विश्वमुपासरे प्रतिमयस्य देवाः यस्य छायामृतयस्य मृत्यः कस्मै देवाय हविषा विधेम यस्ये मे हिमवन्तो महित्वा यस्य समुद्रगूरसयासाः यस्ये मा प्रतिशो यस्य बाहो कस्मै देवाय हविषा विधेम ग्रन्थसि अवदादस्तभाने अभ्येक्षेताम् मनसारेजमाने यत्राधितो रमुदितव्येऽधिकस्मै देवाय हविषा विधेम येन नद्यौरुग्रा पृथिवी च दृढे येन सुमस्तभितैर्येन नाकः यो अन्तरिक्षेरजसो विमानस्मै देवाय हविषा विधेम आपोहयन्महतेर्विश्वमायन्द्रक्षन्दसाना जनयन्तेरग्नेम् ततो देवानान्निरवर्तता तुलेखः कस्मै देवाय हविषा विधेम यश्चिदापो महिना पर्यपश्चद्दक्षन्दधाना जनयन्तेरग्नेम् यो देवेष्वभिदेवये कालेत् कस्मै देवाय हविषा विधेम आकोतिमग्न्यम् प्रीतज्ञस्वाहा मनोमेधामग्न्यम् प्रीतज्ञस्वाहा चित्तम् विज्ञातमग्न्यम् प्रीतज्ञस्वाहा वाचो विधतिमग्न्यम् प्रीतज्ञस्वाहा प्रजापतदेवनमे स्वाहाग्नये वैश्वानदाय स्वाहा विश्वे देवस्य नेतुर्मत्तो वणेत सख्यम् विश्वे रायुद्धयज्ञम् वणेत पुष्यते स्वाहा मासुभित्था मासुरिषोदृगुहस्तवीणयस्पतो अम्बधिष्णुवीरयस्वाग्निश्चेदम् करिष्यथ रघुंहस्तदेव पृथिविस्वस्तया श्रीमाया स्वधया कृताधि दुष्टम् देवानामिदमस्तु हव्यमरिष्टात्वमुदिः यज्ञे अस्मिन् मित्रैतामुखान्तपैषामाभेदि एतान् ते परिददाम्यभित्यै द्वन्नः सर्पिराशुः प्रत्रोः तावरेण्यः सहसस्पुत्रो अद्भुतः परस्या अधिसम्भतो वरागम् अभ्यातर यत्राहमस्मितागम् अव परमस्यात्परावतो रोहितस्वरिहागिः पुरेश्वरप्रियोऽग्नेत्वन्तरामृधः श्रीरत्नम् मातुलस्यामुपस्थे विश्वान्यज्ञे वजुनानि विद्वान् मैनामद्रिषामातपसाभिचोदितोऽन्तरस्यागम् शुक्रज्योतिर्विभाहि अन्तरग्ने रुदात्तमुखादे सदने स्वे तस्यास्त्वगुम्हरसातमञ्जातवेद शिवो भव शिवो भोक्त्वा पश्यमग्नेऽथोदेन शिवस्त्वम् शिवाकृत्वानि सर्वाः स्वायोनि विहासदः यदग्नेदानि कानि चाते दारूणि दध्वसि तदस्तुतोभ्यमद्भुतम् तज्जुषस्वजविष्ठ यदस्त्युपजिह्मिकायद्वम्रो अधिसर्पदि सर्वम् तदस्तु ते घृतम् तज्जुषस्वजविष्ठ रात्रिकम् रात्रिमप्रजातम् भवन्तो श्वागेव तिष्ठते घासमस्मै राजस्तोषेण समिषामदन्तोऽग्नेवाते प्रतिवेशारिषाम नाभावधिव्याः समिधानमग्निकम् राजस्तोषाय बृहते हवामहे इदम् मदम् बृहदुत्थैर्यजर्मम् चेतानमग्निम् पतनादुदासहिम् यास्येन अभेत्परेण व्याधिनेरुवणा उता
ये नगतिष्ठाभ्याम् मलिम् भ्रोन्दम्भेस्तस्करागुम् उता हनोभ्यागस्तेनान् भगवस्तागस्पङ्खादसुखादितान् ये जने तु मलिम् भवस्तेनादस्तस्करावने ये दक्षेष्वघायवस्तागस्ते तथामिदम् भयोः यो अस्मभ्यमलाधीयाद्यश्च नो द्वेषते जनः निन्दाद्यो अस्मान् दिप्साच्च सर्वम् तम् अस्मसा कुरु सगुंसितम् मे ब्रह्म सगुंसितम् वीर्यम् बलम् सगुंसितम् क्षत्रम् विष्णुजस्याहमस्ति पुरोहितः उदेराम् बाहुवतिरमुद्वर्चमुदुबलम् क्षिणामि ब्रह्मणा मित्रानुन्नयामि स्वागुम् अहम् अग्निरमृतोऽभवद्वयोभिर्यते नन्द्यौरजनयत् सुरेताः विश्वारूपाणि प्रतिमुञ्चते कविः प्रासावे भद्रम् दिपते चतुष्पदे विनाकमक्षत्स पितामरेण्यानुप्रयाणमुषसो विराजति न तोषा सा समनसा विरूपे धापले ते शिशुमेकगम् समेति द्याभाक्षामा रुक्म अन्तर्विभाति देवान्धारेन्द्रविनोदाः सुपर्णोऽसि गुरुत्माः त्रिवृत्ते शिरोगायत्रम् चक्षुस्तोम आत्मा रामते तनोर्मामदेव्यम् बृहद्रथम् तरे पक्षौ यज्ञायज्ञियम् पुच्छम् छन्दाकस्यङ्गानिधिष्ठयाः शफायजोगुंषि नाम सुपर्णोऽसि गुरुत्माम् दिवम् गच्छ सुभःपदा अकर्णेणैयज्ञमध्वरम् विश्वतः परिभूरसि स यद्देवेषु गच्छति सोमयास्ते मयो भुवभूतयः सन्ति दाशुषेः ताभिर्नो विता भव अग्निर्मोर्धा भवः त्वन्नः सोमया ते धामानि तत्स पितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो नः प्रचोदयात् अचित्तेयच्च क्रमादे वेदने दीनैर्द्रक्षे प्रभूते पौरुषत्वदाः देवेषु च सवितर्मानुषेषु चत्वन्नो अत्र सुमतादनागसः चोदरे सुनृपाणाम् चेदन्ते सुमतीनाम् यज्ञम् दधे सरस्वती आवीरवी कन्या चित्राय सरस्वती वीरवक्त्रे धियम् धात् नाभिरच्छद्रगुम् शरणगुम् सजोषादुराधरणम् कृणते शर्मयगुंसत् पोषागा अन्वेतुनः पोषारक्षत्वर्वतः पोषावाजगुंसनोतुनः शुक्रन्ते अन्यद्यजयन्ते अन्यद्विषलोके अभनेद्यौरिवासि विश्वाहि माया अवधिस्वधावो भद्राते पोषम् विहरादिरस्तु ते मध्वन्तस्वतमसो महित्वानागन्तस्थुरुशक्तिरेतदः विष्णुर्यद्धावद्भृषणम् मदच्युतम् वयोनसीदन्नसि परिघटिप्रिये प्रचित्रमर्कम् कृणते तुराय मारुताय स्वतमते सवध्वम् ये सहारुम् विदहता दहन्ते रेजते अग्ने पृथिवी मखेभ्यः विश्वे देवा विश्वे देवाः यावानपृथिवी इमम् सिद्ध्रमद्यति विस्पृशम् यज्ञम् देवेषु यच्छताम् प्रभोर्वजे पितरानव्यते भद्गेर्भ्यकृणद्धकम् सदनेतस्य आनोद्यावापृथिवैदैव्येन जनेनयातम् महिमाम् वरोधम् अग्निग्रस्तोमेन बोधयतमिधानो अमर्त्यम् हव्या देवेषु नो दधते सह व्यवाणमर्त्यपुषिग्दूतश्च नोहितः अग्न्यर्थिजातमृण्वते शर्णा भवन्तु वाजे वाजे विष्णुम्।
विष्णोक्रमाहाग्रिमादिहागायत्रम् छन्दारोह पृथिवीमनु विक्रमस्तु निर्भक्तः स यम् विष्णा विष्णाक्रमास्तभिजस्तिहात्रेष्टुभम् छन्दारोहान्तरिक्षमनु विक्रमस्तु निर्भक्तः स यम् विष्णा विष्णाक्रमास्य राजीयतो हन्ता जागतम् छन्दारोहदिवमनु विक्रमस्तु निर्भक्तः स यम् विष्णा विष्णाक्रमोदिशत्रो यतो ष्टुभम् छन्दारोहदिशो न विक्रमस्व निर्भक्तः स्वयम् दुष्मः आक्रन्दग्निस्तनयम् निपद्योः क्षामावेरिहद्विरुधस्व मञ्जन् सद्योदिज्ञानोभिः विद्धो अक्षदारोदसी भानुना भात्यन्तः अग्नेभ्यावर्त्यन्नभिनावर्तस्वायुधावर्त्यसा संज्ञा मेधयाः प्रजयाधनेन अग्ने अङ्गिरः शतन्ते सम्पावृतः सहस्रन्तमुपावृतः तासाम् पोषस्य पोषेण पुनर्नो नष्टमागधि पुनर्नो रयिमागधि पुनरोद्यानिवर्तस्त पुनरग्नैषायुषा पुनर्नः पाहि विश्वतः सहरय्यानिवर्तस्वाग्ने बिम्बस्वधारया विश्वप्सृजा विश्वतस्परे उदुत्तमम् वर्णपाशमस्मदबाधवम् विमध्यमग्निश्रथाय अथा वयमादित्यव्रतेदवानागसो अधितये स्याम आत्माहारिणमन्तरभोर्ध्वस्तिष्ठादिचाचलिः विचस्पादर्वाञ्छन् तस्मिन् राष्ट्रपतिश्रया अग्रे बृहम् नृषदामोर्ध्वो अस्थान्यद्यग्निवान्तमसोज्योतिषागार अग्निर्भादुरादृशतास्कङ्गाजातो विश्वासद्माहान्यप्राः श्रीदत्तम् मातुरस्या उपस्थे विश्वान्यज्ञे वयुनान् विद्वान् मैनामर्त्यजा मातपदाभिजोदितोऽन्तरस्यागुम् शुक्रज्योतिर्विभाहि अन्तरग्ने ऋदात्मपुखारे सुदने स्मे तस्यात्मकम् हरसादवम् जातवेद शिवो भव शिवो भवोत्त्वा मह्यमग्नेऽथोऽसीद शिवस्त्वम् शिवाकृत्वादिशः सर्वास्वायव्यानि विहासदः हगुंसस्तु चिदर्मधुरन्तरिक्षसद्भवता वेदिरतिसद्दोषदेशद्रजारितम् बृहद् दिवः परिप्रथमम् यज्ञे अग्निरस्मद्वितीयम् परिजातवेदाः तृतीयमप्सुलर्मणाजस्रमिन्धानयेनञ्जरते स्वाधीः विद्माते अग्ने त्रेधा त्रयाणि विद्माते सद्मनिभृतम् पुरुत्रा विद्माते नाम परमम् गुहायद्विद्वातमुत्सङ्गः समुद्रे त्वा निर्मना अप्सन्तम् दक्षारीधे दिवो अग्नबोधन् तृतीये त्वारजितस्थिभागम् समृतस्य योनौ महिषा अहिम्वन् अक्रन्ददग्निस्थनयम् निवद्योः क्षामारेरिहद्विरुधः समञ्जन् सद्योदिज्ञानोभिः विद्धो अख्यदारोदसे भानुना भात्यन्तः उषित्पावको अरतिस्तु मेधामर्तेष्वग्निरमृतो निधारे यद्यधूममरुषम् परिभ्रदुच्छुक्रेण शोचिताद्यामिनक्षते विश्वस्य केतद्भुवनस्य गर्भ आरोदसे अवृणाज्जायमानः वेणुम् चिदद्रिमभिनत्परायञ्जनायदग्निमयदन्तपञ्च श्रीरामुदारो धरुणो रजीणाम् मनीषाणाम् प्रार्पणः सोमगोपाः वसोः सोनः सहसो अप्सुराजा विभात्यग्रगुषसामिधानः यस्ते अद्य कृणवद्भद्रशोचे भूपन्दे वृतवन्तमग्ने प्रसन्नय प्रतराम् वस्यो अर्चाभिद्युम्नम् देवभक्तय्यविष्ठा आरम्भजसौ सर्वेष्पज्ञमुक्थमुक्थाभजस्य माने प्रियसूर्यो प्रियो अग्नाभवात्युद्यातेन भिनदुजनित्वैः वामग्ने यजमाना अनद्यो न विश्वापसूलिदधिरे भार्याणि
प्रजाद्रविणमिच्छमाना व्रजङ्गोमन्दमुदितोमिमव्रुः ऋषाणोर्क्मौर्याव्यद्यौ दुर्मरिणमायुश्रियेणुचानः अग्निरमृतो अभवद्वयोभिर्यदे नन्द्योर्जनयत्सुरेताः अन्नपदेऽन्नस्य नो देत्यन भीमस्य सुष्मिणः प्रप्रदातारन्तारिणवोर्जन्नोधेद्विपदे चतुष्पदे उदत्वा विश्वे देवा अग्ने भरम् द्विजित्तिभिः स्वनाभव शिवतमः सुप्रदीतो विभावसुः एतग्ने ज्योतिष्मानयादिभिमेभिरत्यभिस्त्वम् ग्रहभ्यर्भानुभिर्भानुमाहिगुंसे स्तनुवाः प्रजाः समिधाग्निन्दुवश्च घृतैर्बोधयतादिधिम् आस्मिन् हव्यादिभोतना प्रप्रायमग्निर्भरतस्य शृण्मे वियत्सूर्योपलोचते बृहद्भाः अभियः पूर्वम् प्रतनादुरस्थौ देताजदेव्योदिः शिवो नः आपो देवे प्रतिगृह्णे नभस्मै तद्योनेगुणोद्भगम् दुरतावलोके तस्मै नमन्दाञ्जनयः सुपत्नेः मासेव पुत्रम् विभृतास्वेनम् अप्सर्गे सधिष्टमसौषधीर्णरुध्यते गर्भे सञ्जायते पुनः गर्भो अस्योषधीनाम् गर्भो वनस्पतीनाम् गर्भो विश्वस्य भूतस्याग्ने गर्भो अपामसि प्रसज्ञभस्मनायोनिमपश्च पृथिवीमग्ने सर्वम् सृज्यमातृभिस्तम् ज्योतिष्मान् पुनरासदः पुनरासद्यसदनमपश्च पृथिवीमग्ने शेषे मातुर्यथोपस्थेन्दरस्यागम् शिवतमः पुनरोर्जानिवर्तस्त पुनरग्न इषायुषा पुनर्नपाहि विश्वतः सहैर्यानिवर्तस्ताग्ने बिम्बस्वधारणा विश्वप्सृजा विश्वतस्परे पुनस्त्वादित्या रुद्रावसवः समिन्धताम् पुनर्ब्रह्माणो वसुमेधयज्ञैः घृतेन रक्तम् तनवो वर्धयस्व सत्याः सन्त यजमानस्य कामाः बोधानो अस्य वचतो यविष्ठमगुहिष्ठस्य प्रभृतस्य स्वधावः हीयति त्वामनुत्वो गृणादिभण्डारुस्ते तनुवम् वन्दे अग्ने समोधिर्मघावसुपतिः ध्यस्मद्वेषागुंसि अपेतवेतविजसर्पतातोले स्वस्थपुराणाय च नूतनाः पदार्जयमोपदानम् पृथिव्या अग्रण्यमम् पितरो लोकमस्मै अग्नेर्भस्मास्यग्ने पुरेणपतिकम् ज्ञानपतिकामधरणम् मयिते कामधरणम् भोजात् संयावः प्रियास्तनुभस्तम् प्रिया हृदयानिवः आत्मा वो अस्तु संप्रियस्तनुभोमः अयम् सो अग्नेयस्मिन् स्वामविन्द्रस्तुतम् दधे शिखरे वावसानः सहस्रियम् वाजमत्यन्नसप्तिगुंसवान् सूर्यतेजादवेदः अग्ने दिवो अर्णमच्छादिकास्यच्छा देवागुमूचिचेधिष्णियाये या परस्ताद्रोजने सौर्यस्त्रयाश्चावस्तादुपतिष्ठन्तापः अग्नेयत्य दिविवच्च पृथिव्यायोषधेष्वप्सुवायजन्तरिक्षमुर्वादन्धर्वेणस्य भानुरन्तरो निरक्षाः पुरेष्यादो अग्निनः प्रावणेभिः सजोषसः युषदन्तागम् हव्यमाहुतमनवीवायुषो महीः इडामग्ने पुरुदगुम् सगुम् सलिङ्गोऽश्वश्वत्तमगुम् हवमानाय साध स्यान्नस्वो नस्तनयो विजावाग्ने दाते सुमतिर्भो त्वस्मे अयम् तेजो निर्विक्रियो यतो जातो अनोचथाः सञ्जानन्नग्नारोहासानोवद्धयारयम् इदसितया देवतयाङ्गिरस्मद्ध्रुवासीतपरिचितसितया देवतयाङ्गिरस्मद्ध्रुवासीतलोकम् प्रणच्छिद्रम् प्रणासोऽसीदशिवात्मम् इन्द्राग्ने त्वा बृहस्पतिरस्मिनयो नावसीडतम् तास्य सोदोहतः स्वामग्निश्रेणन्ति पृष्ठयः जन्मन् देवानाम् विशः पृष्ट्वालोचने दिवः
समितम् सङ्कल्पेथाकुम् सम्प्रियौरो जिष्णोऽसु मनस्य मानौ इषमोर्जमभितम् वसानौ सम्भावनागौति सम्भृता समुचित्तान्याकरम् अग्ने पुरेष्याधिभावत्वन्नः इषमोर्जयमानाय धेः पुरेष्यत्वमग्नेरहिमान् पुष्टिमागुमसे शिवा कृत्वादिनः सर्वा स्वायोनिभिहासदः भवतन्नस्तमनसौ समोकतावलेपसौ मारिज्ञकौशिकम् दृष्टम् मारिज्ञपदिञ्जातवेदसौ शिवो भवतमज्ञनः मातेव पुत्रम् पृथिवी पुरेष्यमग्निज्ञस्वेजो नामभारुखा ताम् विश्वैः देवैरतुभिः संविधानः प्रजापतिर्विश्वकर्मा विमुञ्चतु एकदस्य पारेण शुक्रम् ज्योतिरजारिण तन्नः परिषदिर्विश्वानरस्वाहा नमस्तु ते निर्दय विश्वरूपे यस्मयम् विचता बन्धमेतम् यमेन तैयम्यासं विधानोत्तमन्नागमधिलोहयेमम् यत्ते देवे निर्दिरा भवन्तरामग्रीवास्वविगत्यम् इदम् एतद्यश्याम्यायुषो न मध्यातसा जीवस्थितमध्ये प्रमुक्तः यस्यास्ते अस्या क्रूर आसञ्जोषाम् बन्धानामवसर्जनाय भूमिरिजित्वा जना विदुर्निरिजित्वाहम् परिवेद विश्वतः असंवन्तमयजमानमिच्छस्तेन स्वेत्यान्तस्करस्यान्वेषि अन्यमस्तदिक्षसादयित्या नमो देवि निर्देतुभ्यमस्तु देवे महन्निरतिम् वन्दमानः पितेव पुत्रम् सेव सोभिः विश्वस्त्रियाजायमानस्तवेदधिरशिरः प्रति सूरे विजष्टे निवेशनः सङ्गमनोऽवसूनाम् विश्वारूपाभिजष्टे सचीभिः देवैव सविता सत्यधर्मेन्द्रोरस्थौ तमलेपथीनाम् संवरत्रा तथातनैराहावान् कणोदना चिन्तामहावटमुद्रिणम् वयम् विश्वाहादस्तमक्षितम् निष्कृताहावटगुम् सुवरत्रगुम् सुचेतनम् मुद्रिणगुम् चिन्त्य अक्षितम् श्रीरा इञ्जन्ति कवयो युगामितम् वदे पृथग् धीरा देवेणुगुम् नया युनक्तधीराभियुगातनोदकृतेनोपतेह बीजम् गिराजसृष्टिस्तफरासम् नो ने दीर्घन्यापक्वमायुज लाङ्गनम् पवीरवगुम् सुसेवगुम् सुमतित्सरो उदिकृषति कामुलिम् प्रथर्व्यम् च पीवरीम् प्रस्थावद्रथवाहनम् सुनन्नप्पालाविचुदन्तु भूमिकम् शुनङ्गीनाशा अभियन्तु वाहान् सुनम् पर्यन्यो मधुनापयोभिः सुनादीरासुनमस्मातु धत्तम् कामम् कामधुगे दुःखमित्राय वरुणाय च इन्द्रायाग्नये पोष्णपोषधेभ्यः प्रजाभ्यः घृतेन सीतामधुनातमक्ता विश्वैर्देवैर्णुमदाभिः ओर्जस्वतीपयसा बिन्दमानास्मान्सीतेपयसाभ्यावृत्सा या जाता पोषधयो देवेभ्यः त्रिगम् पुरा मन्दाम्यबभ्रूणा बहवम् सदन्धामानि सप्तज शतमम् वा अम्बधामानि सहस्रमुदभो नुः अथासुरक्रप्तो यूयमिमम् मे अगतम् कृता पुष्पावदे प्रसोवदे फलिणेरफला उदा अश्वायिव दुरित्वरेर्वेरुधः पारयिष्णवः ओषधेरिमानरस्तद्वो देवेरुपब्रुवे रपाकम् च विघ्ननेर्विरवश्चातयमानाः अश्वत्थेव विषदनम् पर्णेव वदने कृता गोभालयित्किला तदयत्सनवसमूर्णम् यदहम् वाजयन्निवावोषधेरहस्तादधे आत्मा लक्ष्मस्य नश्यति पुराजीवगृभो यथा यदोषधयः सङ्गच्छन्ते राजानस्तमितामिव विप्रस्तमुच्यते भिषग्रक्षोहामीव चातनः निष्कृतिर्नाम वो माताथा यूयग्रस्थसङ्कृतेः सदापत्रिणेः स्तनयतामयतिष्कृता अन्यावो अन्यामवत्मन्यान्यस्या उपावता ताः सर्वावोषधयः संविधानादिदम् मे प्रावतावचः उच्छष्मावोषधीनाङ्गावो घोष्ठादिवेरते
नरकम् नरिष्यन्ति नामात्मानम् तव पौरुषा अभिश्वा परिष्ठास्तेनैव व्रजमक्रमुः ओषधयः प्राजुच्यपुर्यत्किञ्च तनुभागुण्डपः यास्तादत्तुरात्मानय्याः विदुःपरः परुः तास्त्रैलक्ष्मम् विबाधन्तामुग्रो मध्यमशेरिव साकैयक्ष्मप्रपदस्येन गगिदेविना साकम् वातस्य ध्याज्ञा साकन्नश्च निशाकया अश्वापते गुंसोमपते मोर्जयन्ते मुदोजसम् आविक्षिदर्वावोढधेरस्मारिष्टदादये या फलिनेर्या फला पुष्पायाश्च पुष्पिणेः बृहस्पतिप्रसूतास्तानामुञ्चन्तगुंहतः या वोढदयः स्वमराज्ञेः प्रविष्टा पृथिवे मनो प्रासान्तमस्युत्तमा प्रणो देवादवेदुव अपपदन्तेरपदन्ति ममोढधयः परे यन्देवमश्नवामहेनतरिष्यादिपोरुषः यास्त्रैतमुपशन्वन्ति याश्च दूरम् परागताः विहतङ्गत्यलाः सर्वास्मै सन्दत्तभेषजम् मामोर्गत्खनिता यस्मै ताहम् खनामिवः दिवच्चतुष्पदस्माकम् सर्वमस्मनादुरम् ओढदयः संवदन्ते सोमेन सहराज्ञाः यस्मै करोति ब्राह्मणस्तगम् राजन् पारयामसि मानोहिंसे जनिताय पृथिव्यायो वादिवगुम् सत्यधर्मा जजान यश्चापश्चन्द्राबृहतेर्जजानकस्मै देवाय हमिषा विधेम अभ्यावर्तस्व पृथिवीज्ञेन पयथा सह अपान्तेरग्निरिषितोपसर्पदो अग्नेयत्ते शुक्रैयच्चन्द्रैयत्पूतैयद्विज्ञियम् तद्देवेभ्यो भरामसि इषमोर्जमहमित आददस्य धाम्ना अमृतस्य योनेः आनोगोषविषत्तोषधेरुजहामिषेदिमृजामीवाम् अग्नेतवश्रवोपयोपहिभ्राजन्तर्चयो विभावतो बृहद्भानोदवसावाजमुख्यम् दधाति दासुदेकवे यद्यन्नग्ने पथयस्व जन्तुभिरस्मे रायो अमर्त्या सदृशतस्यवपुषोविराजिप्रणक्षिताजगौरयम्पाद्यादवेदस्युसस्तिभिर्मन्दस्वधेतिभिः एकिषस्कन्दसद्भूरिवेदरस्तित्रोदयोभामजाताः पावकवर्चा शुक्रवर्चा अनोनवर्चा उदयरिति भारुणाः पुत्रः पितरा पितरन्नुपावस्य भेवृणक्षिरोदधि ृतावानम् महिषम् विश्वजर्षिणिमग्निगुम् सुम्नायदधिरे गुरो जनाः सुकर्णकम् सप्रशस्तमन्ता विराधे ब्रह्मानुषा युगा निष्कर्तारमद्भरस्य प्रजेनक्षगन्तगौनाथदे महे राजम् भगोनाम् सुजम् कविकृतम् प्रलक्षितानतिगौरयम् चिरस्थपरिचितमोद्भजिनश्रयद्भन्तया देवतया यस्मद्ध्रुवासीदत आप्यायस्वतमे कृते विश्वतः स्वामवृष्णियम् भवावाजस्य तम् कथे सन्ते पजागुंसि समुजन्तु वाजाः संवृष्णियान्नभिमादिषाः आप्यायमानो अमृताय सोमति विश्ववाजस्युत्तमानि धिष्वा अभ्यस्थाद्युष्वा प्रदनालादेस्तदग्निराहतु सोमाः बृहस्पतिः सविता तन्माः पूषामाधात् सुकृतस्य लोके यदक्रन्दः प्रथमम् जायमानमुद्यान् समुद्रादुतमापुरीषान् शयनस्य पक्षाहरिणस्य बाहो वस्तु सञ्जनिमतत्ते अर्वन् अपाम् पृष्ठमधिरोधरणे समुद्रमभिदः पिण्वमानम् वर्धमानम् महाज पुष्करम् दिवो मात्रया वरिणा प्रथस्व ब्रह्मणि ज्ञानम् प्रथमम् पुरस्ताद्विषे मदः सुदृशो वेनावः स बुद्ध्या उपमास्य विष्ठा सदस्य निमसनश्च विवः हिरण्यगर्भस्तमवर्तताग्रे भूतस्य जातप्रतिरेकासीत् सदाधारपृथिवेन्द्यामुदेमाय कस्मै देवाय हमिषा विधेम दक्षश्च स्कन्दपृथिवीमनुद्यामिनञ्चयोर्वः यदीरय्यो निमनुसञ्चरन्तम् दप्सञ्जहोम्यनु सप्तहोत्राः नमोऽस्तु सर्वेभ्यो ये केच पृथिवीमनो
ये अन्तरिक्षे ये दिविदेभ्यः सर्पेभ्यो नमः ये गौरोचते दिवो ये वासूर्यस्य रश्मिषु एकामप्सुरतः कृदन्तेभ्यः सर्पेभ्यो नमः यायो यादुधानानान्ये वामनस्पते गौरणो ये वामटेर्षेरेतेभ्यस्तर्पेभ्यो नमः ध्रुवाभिधरुणास्तदा विश्वकर्मणा सुकृता मात्वादमुद्र उद्वधेन्मासु वर्णोऽव्यसमाना पृथिवेन्द्रगुह प्रजापतिष्पादादयतु पृथिव्याः पृष्ठे वृहस्पतिम् पृथस्पतिम् प्रथमधिपृथिव्यधिभोरधिभोभिरस्तरिदिविश्वधाया विश्वस्य भुवनस्य धर्त्रे पृथिवीम् यच्छ पृथिवेन्द्रगम् हमध्वीम् माहिगम् सेर्विश्वस्मै प्राणाय पाणाय ज्ञानाय दानाय प्रतिष्ठायै चरित्रायान्यस्वाभिमानमत्यास्तस्याधर्तिरासन्दमेनतया देवतयाङ्गिरस्मद्ध्रुवासि काण्डाः काण्डात् प्रदोहन्ते परुढः परुढः परे एवानो दोर्वे प्रतनसहस्रेण शतेन च यासेन प्रतनोषसहस्रेण विरोहति तस्याश्च देवेष्टके विधेम हविषा वयम् अषाढादिनहमानासहस्पारादे सहस्पारादि यतः सहस्रपदनः सहस्रपदन्यतः सहस्रवीर्यादितामानिन्वा मधुवातारितारिते मधुक्षरन्ति सिन्धवः माध्वेन्नः सन्तोषधेः मधुरक्तमतोषधि मधुमत्पार्थिवगौरजः मधुर्द्यौरस्तु नः पिता मधुवान्मा वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वेर्गावो भवन्तु नः महेद्यौ पृथिवेदन इमै यज्ञम् मिमिक्षताम् विवृतान्नाभरेमभिः तद्विष्णाः परमम् पदम् सदा पश्यन्ति सूरयः दिवे वचक्षुरादतम् ध्रुवादिपृथिविषहस्वपदम् यतः श्रुता देवेभिरमृतेनागाः यास्ते अग्ने सूर्येऋतमुद्यतो दिवमा तन्वन्ति रश्मिभिः ताभिः सर्वाभिरुचे जनायनस्कृते यावो देवाः सूर्येरुतो गोष्पश्वे ऋजारुतः इन्द्राग्नेताभिः सर्वाभिर्नो धत्त बृहस्पते विराज्योतिरधारयत् सम्राज्योतिरधारयत् स्वराज्योतिरधारयत् अग्ने युक्ष्वाभिर्वाश्वासो देव साधवः अहम् वहन्त्याशवः युक्ष्वाहिदे बहूतमागुम् अश्वागुम् अग्नेरथेरिव निहोता भूर्यस्तदः दर्प्तश्च स्कन्दपृथिवीमनुद्याभिमञ्जयोमयश्च पूर्वः ऋयय्योनिमनुसञ्जरन्दम् दप्सञ्जहोऽप्तहोत्राः अभोदिदम् विश्वस्य भुवनस्य वादिनमग्नेर्भैश्वानरस्य च अग्निर्ज्योतिषाज्योतिष्मान् रुक्मो वर्चसा वर्चस्वान् ऋजेत्वाविच्छन्ति सरितो न धेनाः अन्तर्हृता मनसा पूजमानाः गतस्य धारा अभिजागसेमे हिरण्ययो वेदतोऽभ्यासाम् तस्मिन् सुपर्णामधुकुलानि भजन्नास्ते मधु देवताभ्यः तस्यादरे हरिणः सप्ततीरे स्वधान्वहानामृतस्य गर्भम् पयसागमञ्जन् सहस्रस्य प्रतिमाम् विश्वरूपम् परिवृन्धि हरसामाभिवृक्षः शतायुगम् गृह्णे चीयमानः इमम् माहिगुंसेर्निपादम् पशूनागुम् सहस्राक्षमेधा चीयमानः महिमारण्यमनुते दिशामितेन चिन्वानस्तनुभवनिषीदा पादस्यर्धाजम् वरुणस्य नाभिमश्वञ्जज्ञानगुंसरिरस्य मध्ये शिशुन्नदीनागुम् हरिमद्रिबुद्धमग्ने माहिगुंसेः परमे व्योमन् इमम् माहिगुंसेरेकदर्भम् पशूनाम् कनिक्कदम् वाजिनम् वाजिनेषु गौरवारण्यमनुजे दिशामितेन चिन्वानस्तनुभवनिषीदा अजस्रविन्दुमरुडम्भुरण्यमग्निमेदे पूर्वजित्तौ नमोभिः सर्वभिर्दुषकल्पमानोकाम् माहिगुंसेरृजिमिम् विराजम्
इमगुं समुद्रगुं सदधानमुत्सं विच्यमानं भुवनस्य मध्ये गृहन्दुहानामदिजञ्जनायाग्नेमाहिगुंसेः परमे व्योहन् गवयमारण्यमुदेन जिन्वानस्तनभोनिषेदा वरोक्तिम्बट्टुर्वरुणस्तनाभिमविञ्जज्ञानागौरजः परस्मात् महीगुंसा हस्त्रेण सुरस्य भाजामग्नेमाहिगुंसेः परमे व्योमन् इमामोर्नायम् वरुणस्य मायाध्वजम् वसूनाम् दिवनाम् च दुष्पदाम् पृष्टप्रजानाम् प्रथमम् जलित्रमग्ने माहिगुंसेः परमे व्योमन् उष्णमारण्यमनुजयदिशामितेन जिन्वानस्तनुमानिधीरा पृथिव्या दिवस्परि येन प्रजा विश्वकर्माव्यारक्तमग्नेहेण परितो अजाक्यग्नेन सा वा पश्यन्त्यलितारमग्ने प्रजालोहमायन्दुपमेऽध्यासस्तया देवा देवतामग्रायन् शरभारण्यमरुदेन जिन्भानस्तनुभोनिषीरा इन्द्राग्नेरोदनादिवः परिवाजेषु भूषसः तद्वाञ्चेऽधिप्रवीर्यम् शिरसद्वृत्रपुतसनो दिवाजमिन्द्रायो अग्नेशुभुरेशवर्यात् इरद्यन्तापसव्यस्य भूरेः सहस्तमा सहसा वाजयन्ता प्रजर्षेभ्यः प्रदनाहवेभक्तपृथिव्यादिनिदाधे दिवश्च प्रसन्धभ्यः प्रगिरिभ्यो महित्वा प्रेन्द्राग्ने विश्वाभुवनात्यन्या मरुदायस्य हि क्षये पाथादिवो विमहसः सदुगोपातमोजनः यज्ञैर्वा यज्ञवाहदो विप्रस्य वामदीनाम् मरुदश्रुताहवम् श्रियतेकम् भानुभिस्तम्यमिक्षिरेतेन अस्तुभिस्तरक्मभिस्तु खादयः एवासीमन्तरिष्मिणाभीरवोभिद्रे प्रियस्य मारुतस्य धाम्नः अवदेहेण उदुत्तमम् कयानश्चित्राभुवदूते सदारुधस्तखाः कयानिष्ठया मृता को अद्ययुम् ते धुरिगारुतस्य सुवीवतो भामिनो दुर्हृणायोन् आसन्निषोन्हृत्स्वदोमयो भोजयेणमृत्यामणधत्तरीवान् अग्नेणया देवानागुंसन्नो भवन्तु वाजे वाजे अप्सग्नेषिष्टमसौषधीरणरुध्यते गर्भे सञ्जायते पुनः वृषासोमद्विमागुम् अधिवृषादेवृषव्रतः वृषाधर्माणिदधिरे इमम् मे वरुणतत्त्वायामित्तम् नाग्ने सत्त्वम् न अग्ने ॐ अपान्त्वेमम् सादयाम्यपान्त्वोद्वन् सादयाम्यपान्त्वाभस्मन् सादयाम्यपान्त्वा ज्योतिषसादयाम्यपान्त्वायने सादयाम्यन्नमे सदने सीतसमुद्रे सदने सीतसलिले सदने सीतापाङ्क्षये सीतापागुंसधिसीतापान्त्वा सदने सादयाम्यपान्त्वाधस्थे सादयाम्यपान्त्वा पुरीषे सादया ्यपान्त्वायोनौ सादयाम्यपान्त्वापाशति ्यम् दक्षिणा विश्वकर्मादस्य मनो वैश्वकर्मणम् ग्रहेष्मादस्तृष्टग्रहेष्मे दृष्टुभैनमैडादन्तर्यामोऽहन्तर्यामात् पञ्चदशः पञ्चदशा बृहद्बृहतो भरद्वाजरिभ्य प्रजापतिगृहीतयात्मयामागृह्णामि प्रजाभ्योऽयम् पश्चाद्विष्वव्यजात्तस्त्रिलक्षर्वैश्वव्यजतम् वर्षाणिताक्षुरार्यजगल्लीवारिणीजगत्यारिक्षमृक्षमाच्छुक्रः शुक्रात् सप्तदशः सप्तदशाद् वैलोकम् वैलोकाद्विश्वामित्रदशः प्रजापतिगृहीतयात्मया
चक्षुर्गृह्णामि प्रजाभ्यमुत्तरात् सुभस्तस्य श्रोत्रगम् सौभगम् सरच्छ्रौद्यरुष्टुप्छारद्यरुष्टुभस्पारज्ञस्पारान् मन्थि मन्थिरेकविपुंसदेकविपुंसात् वैराजम् वैराजाद्यमदग्निः प्रजापतिगीतया श्रोत्रम् गृह्णामि प्रजाभ्य इदमुपरिपदिस्तस्यैवाङ्मानीहे मन्तो वाचाजनः पङ्क्तिर्है मन्ते पङ्के निधनवन्निधनवदात्रयणात्रिणवत्रयस्त्रिंशावत्रणवत्रयस्त्रिंशाभ्यामंसात्वरदेवदेशात्वरदेवताभ्याम् विश्वकर्मरणि प्रजापति गृहीतया प्रजावाचम् गृह्णामि प्रजाभ्यः राजेशाम् वसन्तरतो नामज्ञर्देवता ब्रह्मद्रविणम् द्रवत्सामस्तौ पञ्चदशवर्तनस्त्रवर्मयः कृतमयानाम् पुरो वातो वादस्यानघनिषद्दक्षिणा दिशाम् हेत्मवतो नामिन्द्रो देवता क्षत्रम् द्रविणम् पञ्चदशस्तोमस्तौ सप्तदशवर्तनिर्दित्यवाड्मयस्त्रेतायान दक्षिणा द्वातो वादस्वनादमृढिप्रदेशे विश्वे देवा देवता विद्रविणगुम् सप्तदशस्तोमस्तभुवेकविगुंसवत्तरिस्त्रिवत्सोमयोद्वापरोजानाम् पश्चाद्वातो वातो हभो नविहृदीदेशरदूनाम् मित्रावरुणो देवता पुष्टम् द्रविणमेकविगुंसस्तोमस्तभुत्रणवत्तनिस्तुर्यवाग्मयास्कन्दोजानामुत्तराद्वातो वातः ृहत्पजद्देवतावर्चाद्रविणम् कृणवस्तोमस्तमुत्रयस्त्रिंशवत्तरिपृष्ठवाग्भयोरजानाम् विष्पग्वातो वातस्तु बन्दर्षः पितरः पितामहाः परेवरेते अप्पान्तु तेनो बन्तस्मिन् ब्रह्मन्नस्मिन् क्षत्रेमाशिष्यस्याम् परोधायामस्मिन् कर्मन्नस्याम् देवहो ध्रुवक्षिधिर्ध्रुवयोधिध्रुवाधिध्रुवायो निमासीदसाभ्या मुख्यस्य केतम् प्रसवम् पुरस्तादश्विनाः ध्वर्योधालयदामिहत्वा क्षेदक्षपिदेहदेतदेवत्रा पृथिवे बृहदेरवाणा वासस्थातनुवासम् विशस्वपिते वैधितो न वासुषे वाश्विनाः भर्योदादयनामिहत्वा पुलायिनेव सुमदेव योधारयन्नावद्भबहुलगम् सुवीरम् अपामजिन्दुर्मजम् बाधमाना राजस्पोषे यज्ञपति मा भजन्ते सुवर्धे हियजमानाय पोषमश्विना भर्योदादयनामिहत्वा अग्नेः पुरेशमसि देवयामेतान्ता विश्वे अभिगृणन्तु देवाः स्वामपृष्ठाभिधमदेहदेश प्रजावदस्मेऽद्रविनाविदस्वाश्विनाः भर्योदादयतामिहत्वा दिवोमोर्धाजपृथिव्यानाभिर्विष्टम् भजे दिशामधिपत्रे भुवनानाम् ओर्मिर्धप्सो अपामसि विश्वकर्मा दर्शिरश्विना धर्योदारेणाभिहत्वा सजोरर्दुभिः सजोर्विधाभिः सजोर्वसुभिः सजोरुद्रैः सजोरादित्यैः सजोर्विश्वैर्देवैः सजोर्देवैः सजोर्देवैर्वयोनाधैर्वैश्वानराश्विनाद्भर्योदारेणाभिहत्वा प्राणम् मे पाह्यपानम् मे पाहिव्यानम् मे पाहि चक्षुर्म उर्व्याविभाहि श्रोत्रम् मे श्लोकयापस्मिन् वौषधेर्जन्मद्विभाहि चतुष्पादव दिवो वृष्टिमेरया प्रगर्वयस्पृष्टच्छन्दो नित्यवाग्मयो विराच्छन्दः पञ्चाभिर्वयो गायत्रे छन्दस्तु भत्सो वयमुष्मिहा छन्दस्तु विजवाग्मयो नृष्टुच्छन्दः पृष्ठवाग्मयो बृहदे छन्दमुक्षावयस्ततो बृहदे छन्दरिणभो वयः कवच्छन्दो धेनुर्वयो जगदे छन्दो नद्वानुवयः पङ्क्तिश्छन्दो भक्तो वयो विमलम् छन्दो विष्णुर्वयो विशालम् छन्दः पुरुषो वयः स्तन्त्रम् छन्दो
व्याघ्रोवयोनाधृष्टम् छन्दस्य गुम्भोवयच्छदिच्छन्दो विष्टम् भोवयोऽधिपतिश्छन्दः क्षत्रम् वयोमयन्तम् छन्दो विश्वकर्मा वयः परमेष्ठे छन्दो मूर्धा वयः प्रजापतिश्छन्दः इन्द्राग्ने अव्यथमानामिष्टकान्द्रगुंहतम् युवम् पृष्ठे नद्या वा पृथिवी अन्तरिक्षम् च विपाशताम् विश्वकर्मा त्वादादयत्वन्तरिक्षस्य पृष्ठे यजस्पते प्रधस्पते भास्पते कौसौरिमते मायाभ्याम् भास्या पृथिवी भोर्वन्तरिक्षमन्तरिक्षम् यच्छान्तरिक्षम् दृगौहान्तरिक्षम् वाहिगंसेर्विश्वस्मै प्राणाय पानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय वायुस्वाभिमासुमज्ञा स्वस्या छर्दिनासन्तमेन दयाधे ्राजेदिग्विराजेदिक्स्वराडस्तुजेदिगधिपत्यधिबृहदेदिकायम् मे पाहि प्राणम् मे पाह्यपानम् मे पाहि ज्ञानम् मे पाहि चक्षुर्मे पाहि श्रोत्रम् मे पाहि मनो मे जन्मवाचम् मे पिन्वात्मानम् मे पाहि ज्योतिम् मे यच्छ माछन्दः प्रमाछन्दः प्रतिमाछन्दस्तेभिश्छन्दः पञ्चच्छन्द उष्णिहाछन्द बृहदीछन्द अष्टच्छन्द विराच्छन्द गायत्रे छन्दस्तिष्टच्छन्द जगदीछन्दः पृथिवीछन्दोऽन्तरिक्षम् छन्दोऽव्यौच्छन्दस्तमाश्छन्दो नक्षत्राणि छन्दो मनश्छन्दो वाक्छन्दकृशिश्छन्दो हिरण्यम् छन्दो गौश्छन्दो जाछन्दोऽस्वच्छन्दः अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता नित्या देवता विश्वे देवा देवता मरुतो देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता मूर्धा निराध्रुवादिधरुणा यन्त्रिजगमित्येधेत्वोर्जे त्वा दृश्ये त्वा क्षेमाय त्वा यन्त्रीरा ध्रुवादिधरणी धर्त्यधित्यायुषे त्वा ौजसे त्वापरायत्वा आशुस्त्रवृद्भान्तः पञ्चदशो व्योमसप्तदश प्रोत्यष्टादशस्तपोनवदशोऽभिवर्तस्त विगुंशो धरुणरेक विगुंशो वर्चो त्वा विगुंशः सम्भरणस्त्रयो विगुंशो योनश्चतुर्विगुंशो गर्भाः पञ्च विगुंश भोजस्त्रिणवक्रतुरेक त्रिगुंश प्रतिष्ठात्रय त्रिगुंशो बृद्धश्च पिष्टपञ्चदस्त्रिगुंशो नाकश्च त्रिगुंशो विभक्तोऽष्टाचत्वारिगुंश धर्तश्चतुष्टोमः अग्नेर्भागोऽधिदीक्षाया आधिपत्यम् ब्रह्मकृतम् द्रुवत्स्वामयिन्द्रश्च भागोऽधिविष्टोमाधिपत्यम् क्षत्रज्ञस्पदम् पञ्चदशस्तोमो दशक्षराम् भागोऽधिधातुराधिपत्यम् चरित्रज्ञस्पदम् सप्तदशस्तोमो मित्रश्च भागोऽधिवरुणश्चाधिपत्यम् दिवो वृष्टिर्वादाः स्मृतानेकविगुंशस्तोमोदित्ये भागोऽधिपोष्णाधिपत्यमोजस्पृतन्त्रणवस्तोमा भागोऽधिरुद्रानामाधिपत्यम् चतुष्पात्स्तम् चतुर्विगुंशस्तोमहादित्यानाम् भागोऽधिमरुतामाधिपत्यम् गर्भाः स्मृताः पञ्च विगुंशस्तोमो देवस्तदमिदर्भागोऽधिबृहस्पतेराधिपत्यगुम् समेते द्विषस्पृताः चतुष्टोमस्तोमो यावानाम् भागोऽस्यावानामाधिपत्यम् प्रजास्तदाश्चतुश्चत्वारिगुंशस्तोमर्भूणा भागोऽधिविश्वेनाम् देवानामाधिपत्यम् भूतम् निशान्तज्ञस्तुतन्त्रयस्त्रिंशस्तोमः एकयास्तुवद प्रजा अधीयन्त प्रजापतिरधिपतिराधे त्रिभिरस्तुवद ब्रह्मादृज्ञद ब्रह्मणस्पतिरधिपतिराधे पञ्चभिरस्तुवद भूतान्यधृज्यन्त भूतानाम्पतिरधिपतिराधे सप्तभिरस्तुवद सप्तर्षयोधृज्यन्त धाताधिपतिराधे नवभिरस्तुवद पितरोधृज्यन्तादिरधिपत्यादिदेकादशभिरस्तुवदर्तवोधृज्यन्तार्तवोऽधिपतिराधे त्रयोदशभिरस्तु मासा अधृज्यन्त संवत्सरोऽधिपतिराधे पञ्चदशभिरस्तुवदक्षत्रमधिर्जतेन्द्रोऽधिपतिराधे सप्तदशभिरस्तुवदपशवोऽधिर्जन्त बृहस्पतिरधिपतिराधि नवदशभिरस्तुवदो द्रार्यावधिर्जयदामहोरात्रे
ेकविगूषत्यास्तु वदेकसभा पशवासृज्यन्तपरमाधिपतिराजेत्रयो विगूषत्यास्तु वदक्षत्रा पशवासृज्यन्तपोषाधिपतिराजे पञ्चविगूषत्यास्तु वदारण्या पशवासृज्यन्तवायुरधिपतिराजे सप्तविगूषत्यास्तु वदद्यावा पृथिवीव्यैतां वसवो रुद्रा आदित्यानुव्यायन्ते रामाधिपत्यवासे नवविंशत्यास्तु वदवनस्पतयोसृज्यं च सोमोऽधिपतिराधेकत्रिगुंशदास्तु वद प्रजा असृज्यं दयावानाञ्चायावानाञ्चाधिपत्यमाधे त्रयस्त्रिगुंशदास्तु वद भूतान्यशाम्यं प्रजापतिः परमेष्ट्यधिपतिराधे यमेव साया प्रथमाव्यौच्छदन्तरस्याञ्चरधिप्रविष्टा वधोर्जजारणमगजनित्रे त्रयणेनाम् महिमानः सजन्ते छन्दस्पदे उषसापेऽपि शामे समानयो निमनुसञ्चरन्ति सूर्यपत्रे विचरदः प्रजालते केतम् कृण्वाने अजरे भूरिरेतसा ऋतस्य पन्था मनुतिस्रा गुस्तयो घर्मासो अनुजो विषादुः प्रजामेकारक्षत्योऽजमेका प्रथमेकारक्षति देवयूनाम् चतुष्पामाभवद्यादुरीयारेज्ञस्य पक्षामृषया भवन्ति गायत्रेयम् दृष्टुभम् जगतेम दृष्टुभम् कृतर्कैयम् जानाः सुमदाभरम् निजम् पञ्चभिर्धाता विदधा विदय्यत्ता सागस्वयत्पञ्च पञ्च तासामुयन्ति प्रेमेणानारूपाणि कृतवोपसानाः त्रिगुंशत्सारमुपयन्ति निष्कृतगुंसमानम् केतुपतिमुञ्चमानाः विदोगस्तम् वदे कमयः प्रजानते मध्ये छन्दनः परियन्ति भास्वतेः यमतिष्मते प्रतिमुञ्चते न होरात्रे देवी भोर्यस्य व्रतानि विपश्यन्ति पशवो जायमानानारूपा माधुरस्या उपस्थे एकाष्टकादपदादर्श्यमाना जजानगर्भम् महिमानमिन्द्रम् तेन तस्योऽन्वचहन्त देवाहन्तासुराणामभवच्छकेभिः अनानुजामनुजाम् वामकर्त सत्यम् वदन्त्यन्विच्छयेत् बहुजातमस्य तु मतौ यथा योजमन्यावो अन्यामतिमा प्रयुक्ता अभोन्मम सुमतो विश्ववेदा अष्टप्रतिष्ठामपि दद्धिगाधम् बहुजातमस्य सुमतो यथा योजमन्यावो अन्यामतिमा प्रयुक्ता पञ्चव्युष्टेरण पञ्चदोहागाम् पञ्चनाम्ने मृतवो न पञ्च पञ्चदिशः पञ्चदशेन कृताः समानमोर्धेरभिलोकमेकम् ऋतस्य गर्भप्रथमाव्यौषुष्यमामेकामहिमानम् विभक्ति सौर्यस्यैकाचरदृश्यतेन धर्मस्यैकासुवितैकान्निगच्छति या प्रथमाव्यौच्छत्साधेनभवद्यमे सा नः पयस्पति दुक्ष्मोत्तरामुत्तरागम् समाः शुक्रेणोपासुभगेरग्निकेतुः समानमर्थग्नः स्वपस्यमाना बिभ्रति जलामजल उष आगाः ऋतूणाम् पत्रेः प्रथमेकमागागन्धाः नेत्रे च नेत्रे प्रजानाम् एकासदेव बुधो नव्यक्षत्रयेन्नात्मञ्जयति सर्वमन्यत् अग्ने जातान् प्रणुदानः सपत्रान् प्रत्यजातान् जातवेदोऽनुदस्व अस्मे देदेः सुमना अहेणन्तमस्यागुम् शर्मन् त्रिवरोध उद्भिद सहसा जातान् प्रणुदानः सपत्रान् प्रत्यजातान् जातवेदोऽनुदस्व अधिनाब्रोहितुमनस्य मानो वयज्ञस्यामप्रणुदानः सपत्रान् चतुश्चत्वारिपुंशस्त्वमोवच्चोग्रविणपुंषोडशस्त्वमवोजोग्रविणम् पृथिव्याः पुरेशमस्यप्सो नाम
एवश्चन्दो वरिवश्चन्दः शम्भोश्चन्दः परिभोश्चन्द आच्छन्दो मनश्चन्दो व्यधश्चन्दः सिन्धुश्चन्दः समुद्रम् छन्दः सलिलम् छन्दः संयच्छन्दो वियच्छन्द बृहच्छन्दो रथन्तरम् छन्दालिकायच्छन्दो विवधच्छन्दो गिरच्छन्दो भ्रजच्छन्दः सष्टुच्छन्दो नष्टुच्छन्दः ककुच्छन्दः त्रिगुच्छन्दः काव्यम् छन्दो भुवञ्छन्दः पदपम् ष्ठन्दोऽक्षरपम् गच्छन्दो विष्टालपम् गच्छन्दः क्षुरो भृद्वाञ्छन्दः प्रच्छन्द पक्षश्चन्दगेवश्चन्दो वरिवश्चन्दो वयश्चन्दो वयस्कृच्छन्दो विशालम् छन्दो विष्पर्धाश्चन्दश्चतिश्चन्दो दूरोहणम् छन्दश्चन्दोकम् छन्दः अग्निर्वृत्राणि जङ्घनस्त्रविणः सुर्विपन्ययाः समिद्धः शुक्राहुतः त्वगुम् सोमासिसत्पतिष्पगुम् राजोतवृत्रः तम् भद्राधिक्रतुः भद्राते अग्ने स्वनेकसन्दृग्घोरश्च सपाविषुणस्य चारुः नयत्ते सोजिस्तमसावरन्तनर्भस्मानस्तनुभिरेपाधुः भद्रन्दे अग्ने सरसिन्ननेकमुपाकारोचते सूर्यस्य रुषदृशेदृशेण क्तया चिदलोक्षितम् दृशा रूपे अन्नम् सैनानेकेन सुविदत्र अस्मेष्टा देवागुमायतिष्ठ स्वस्ति अगरद्धो गोपाबुदनः परस्पाग्नेर्युमदुदरेवद्युः स्वस्तिनो दिवो अग्ने पृथिव्या विश्वायुर्भेः यजथाय देव यत्सीमहि दिविजानप्रथस्तम् तदस्मासु द्रविणम् देहि चित्रम् यथा होतर्मनुषो देवता च यज्ञेभिः सोनो दहसो यजासि एवानो अद्य समना समानानुसन्नग्नौषतो यक्षि देवान् अग्निवेणे पुरोहितम् यज्ञस्य देवमृत्विजम् होतारकम् रत्रधातमम् पृषासो मध्यमागम् पसि पृषादेव पृषव्रतः पृषा धर्माणि दृशे सान्तपना इदम् हविर्मरुतस्तद्युजुष्टना युष्माकोतीरिषादशः यो नो मर्तो मतपो दुर्हृणादिस्थिरस्यत्रानुमरुतो जिघागुंसात् दृढपाशम् प्रतितमुष्ठेन तपसा हन्तनाथम् संवत्सरेणा मरुतः स्वर्गावृक्षणाः सकणामानुषेषु ते त्वत्पाशान्तमुञ्चन्तगुम्भरः सान्तपनामदिरामादयिष्णवः विप्रीहिरेवागुम्बुषतोलविष्ठविद्वागुम् मृतोगुम् ऋतुपते देह ए देव्या ऋत्विरस्तेभिरग्ने त्वगुम्होत्र नामस्यायजिष्ठः ज्ञेयद्यविशो अध्वरस्य होतत्पावकजो देवेत्वगुम्भिरज्वा ऋतायदादिमहिना विदग्भोरहव्यावहयविष्ठयादे अद्या अग्निना रजमश्चवत्तोषमेव दिवे दिवे यशदम् वीरवत्तमम् वयस्फानामेवहावधुमित्पुष्टिवर्धनः सोमना भव गृहमेधादहागतमरुतो मापहूतना प्रमुञ्चन्तो नो अगुम्भदः पूर्वेभिर्मरुतो वयम् महाभिस्तर्षणीनाम् प्रबुद्धया नीरते वो महागुंसि प्रणामाणि प्रयज्ञमस्त्यर्थम् शास्त्रियम् दम्यम् भागमेदम् गृहमेधीयम् मरुतो विरध्वम् उपयमेति युमतिः सुदक्षम् दोषावस्थोर्हविष्मते हृदातेः उपस्वैनमरमगर्वसोजुः इमाहग्ने वेतमानिहव्याजस्रो वक्षदेवतादिमक्ष प्रतिदनेकम् सुरभेणि विजन्तो क्रीडम् वश्यर्थो मारुतमनर्वाणकम् शुभम् कण्वा अभिप्रकारित अत्या सोनरे मरुतस्पञ्चो यक्षतुषो न सुभयन्तमर्याः देहन्येष्ठा शिशवो न शुभ्रामत्सादो न प्रक्रीडिनः पयोधाः प्रैषामज्ञेषु विसुरे परे जले भोमर्यामेषु यद्धनिञ्जते शुभे ते
ते क्रीडयो धृतयो भ्राजलक्ष्मयस्वरम् महित्तम् पनयन्त धूतयः उपक्वले वयदिर्भयम् मयैव मरुदर्केण चित्पथा स्तोतन्ति कोशा उपगोरथेष्वाघृतमुक्षता मधुवर्णवच्यते अग्निमग्निकम् हवेम सदा हवन्त विश्वतिम् हव्यवाहम् पुरप्रियम् तकम् विजस्मन्धरेणते सुता देवम् घृतश्च्युताः अग्निकम् हव्याय मोढवे इन्द्राग्नेयोजनादिवश्य सद्वृत्तमिन्द्रम् वो विश्वरस्पयेन्द्रन्न वो विश्वकर्मन हविडा वा वृधा विश्वकर्मन हविडा वर्धनेन ॐ अश्वरशिक्षणाय त्वाक्षयम् जिन्वप्रयतिरधिधर्माय त्वा धर्मम् जिन्वान्वितरतिवेत्त्वादिवम् जिन्वसन्धयस्यन्तरिक्षाय त्वान्तरिक्षम् जिन्वप्रतिधिरति पृथिवे त्वा पृथिवीम् जिन्वविष्टम् भवतिविष्टे त्वा वृष्टिम् जिन्वप्रभास्यन्धे त्वाहर्जिन्वानुवादिरात्रे त्वाराज्यम् जिन्वोषिगतिमदुभ्यस्तावसोऽन्जिन्वप्रकेतोऽतिरुद्रे भ्यस्ता रुद्राञ्जन्मसुधीरस्यादित्येभ्यस्ताहित्याञ्जन्मोजोति पितृभ्यस्ता पितरञ्जन्मदन्तरति प्रजाभ्यस्ता प्रजाजन्मपदनाषाढति पदुभ्यस्ता पदोऽन्जन्म रेवदस्य ओढधेभ्यस्तोढधेर्जन्वाभिजरसियुक्तग्रामेन्द्रायत्वेन्द्रम् जन्वाधिपजरसि प्राणायत्वा प्राणञ्जन्मयन्तास्यपानायत्वा भानञ्जन्म सकम् सत्त्वाधिचक्षुषे चक्षुर्जन्मवयोधा अधिश्रोत्राय त्वा श्रोत्रम् जन्म त्रिवृदधि प्रवृदधि संवृदधि विवृदधि सकम् रोहोऽसिने रोहोऽसि प्ररोहोऽस्यरोहो दिवसि को दिवेभश्रिवस्य तिरसि प्राग्निः प्राजेदिग्वधमस्ते देवाधिपदयोग्निरहे देनाम् प्रतिधर्तास्त्वा स्तोमपृथिव्यागस्य त्वाद्यमुक्तमम् विषयत् सभ्रातुरसन्तरगम् सोमप्रदित्यत्ते विराणसि दक्षिणादिग्रुद्रास्ते देवाधिपद इन्द्रो हे देनाम् प्रतिधर्ता पञ्चदश त्वा स्तोमपृथिव्यागश्रयतु प्रमुखमुक्तमम् विषयत् सभ्रातु बृहत्सामप्रदित्यत्ते प्रदेशेदिकादित्यास्ते देवाधिपतयः सोमो हेतीनाम् प्रतिसत्तापन्तपृथिव्यागश्रयतु मरत्प्रदेयमुक्षमव्यधरत्सम्भ्राजुवैरूपम् सामप्रदत्यत्यै स्वराडस्तुदेविष्मे ते देवाधिपतयो वरुणो हेतीनाम् प्रतिसत्तेकविंशस्त्वास्तोमपृथिव्यागश्रयतु निष्केवल्यमुक्षमव्यधरत्सम्भ्राजुवैराजगम् मरुतस्ते देवाधिपदयो बृहस्पतिर्हे देनाम् प्रतिधत्ता तृणवत्रयस्त्रिपुंसौ त्वा स्तोमो पृथिव्यागश्रयताम् वैश्वदेवाग्निमारुते उक्थे अभ्यधरन्ते स्तभ्रेणागुंसाक्वरैव ते रामणे प्रतिष्ठित्यान्तरिक्षायस्ता प्रथमजा देवे देवो मात्रया वरिणा प्रथन्तु धत्ताजमधिपतिष्ठते त्वा सर्वे संविधानानाकस्य पृष्ठे सुवर्गे लोके यजमानम् च साधयन्तो अयम् पुरो हरियेशस्तोऽप्यस्त्यस्तस्य रथगस्तस्य रथोजाश्चरेणानि ग्रामण्यो पुञ्जिकस्थलाजकृतस्थलाजाजातुधाना हेते रक्षाकम् जप्रहेतिरयम् दक्षिणा विश्वकर्मा तस्य रथस्वनश्च रथे चित्रश्चरेणानि ग्रामण्यो मेनकाजकपजन्याजासरसौधङ्क्षणपजवो हेति पौरुषेणप्रहेतिरयम् पश्चाद्विश्वम् तस्य रथ प्रोपष्टा समरथश्चरेणानि ग्रामण्यौ प्रम्लोचम् तेजानम् लोचम् तेजा सरतौ सर्पा हेतिर्व्याघ्रा प्रहेतिरयमुत्तरा सय्यद्वदस्तस्य सेनजिच्चसुरेणश्च देनानि ग्रामण्यौ विश्वाजीत घृताजीता सरसा पापो हेतिर्वाद प्रहेतिरयमपर्यर्वाग्वदत्तस्य दाक्षश्चारिष्टनेमिश्च देनानि ग्रामण्या पूर्वसि
ఆసీత పూర్వజిశ్చిశ్చాసో విద్యుద్భేదరమస్మాజన్ప్రహేదిస్తేభ్యో నమస్తే నామడయన్ తథేయన్ దుష్మాయస్తనాద్వేతితం భోజంభే తథాం న్యాయో స్వాసదనే దాదయాం వ్యవదశ్చాయాన్నవ సముద్రాయ నమః సముద్రస్య దక్షతే పరమేష్ఠే త్వాసాదయతు నిమః పృష్ఠే వ్యజస్పదేం ప్రధస్పదేం విభూమతేం ప్రభూమతేం దివం యచ్చ దివం దృగం హదివం మాహిగం సే విశ్వస్మై ప్రాణాయ పానాయ వ్యానాయో దానాయ ప్రతిష్టాయ చరిత్రాయ సూర్యస్వామ్యా స్వత్యాసంతమైన దయా దేవదయాంగిరస్మద్ధ్రువాసీద ప్రోధనశ్వోనయవసే అవిష్యనయదా మహః సంవరణాద్యస్థా ఆలస్య పాతో అనుపాతి శోచిరథస్పదే వ్రజనం కృష్ణమస్తే అగ్నిర్మూర్ధానివ కగుత్పతి పృథివ్యా అయం అపాగుం రేతాగుం సిజిన్వతే కామగ్నే పుష్కరాదద్య సర్వానిరవంచత మూర్ధ్నో విశ్వస్య బాధతః అయమగ్నిస్య హస్తినో వాజస్య సతిరస్పతిః మూర్ధాగమేరయేనా భవో యజ్ఞస్తరజనశ్చ నేతాభిర్భ్యశివాభిః దేవోర్ధానందేతు వర్షాన్యమగ్నే జగదేహవ్యవాహం అవోజ్ఞస్తమిధాజనానాం ప్రతిథేన వివాజతే ముషాసం యక్ష్మాయుః ప్రవజాముజ్జిహానా ప్రభానవస్య స్రతేనాగమచ్చ అవోచామకమలేవేద్యాయవచో వందారుపృషభాయ విష్ణే దవిష్ఠిరో నమసా స్తోమమగ్నో దివీవ రుక్మముర్మిం చ వశ్రేత్ జనస్య గోపా అజనిష్టజాగ్రవిరగ్నిః సుదక్షః సువితాయ నమ్యతే ఘృతప్రదేకో బృహదాది విస్మృశాద్విమద్విభాజి భరతేభ్యః శుచిః కామగ్నే అంగిరతో గుహాహితమన్వవిందం చిస్విజానం వనే వనే సజాయతే మధ్యమానః సహో మహత్వామాహుః సహతస్పుత్రమంగిరః యజ్ఞస్య కేతుం ప్రథమం పురోహితమగ్నిం నరస్త్రిషధశ్చేతమింధతే ఇంద్రేణ దేవైః సరథకం తపరిఘటతి కన్విహోతా యజథాయ సుక్రతుః వాంచిత్రశ్రవస్తమహవంతే విక్షుజంతమః సోదృష్టేశం పురుప్రయాగ్నే హవ్యాయమోఢవే సఖాయ సంవత్ సంయం చ విడగ్స్తోమం చాగ్నే పరిష్ఠాయ క్షితేనామూర్జోణత్రే సహస్పతే సర్వం సమిజ్ఞమదేభిర్నగ్నే విశ్వాణస్పదే సమిధ్యసేతనామసోన్యాభర ఏ నామో అగ్నిన్నమసోర్జోనపాతమాహువే ప్రియంతేతిష్టమరతిగ్రస్మద్భరం విశ్వస్య దూతమమతం సయోజతే అరటో విష్ణభోజతా సరుద్రవత్స్వాహుతః సుబ్రహ్మా యజ్ఞస్య చ మే వసూనా దేవగుంరాధో జనానాం ఉదస్య శోచిరస్థాదాజుక్మానస్య మేషుషః ఉద్ధో మాతో అరుణాతో దివిశ్రుషః సమగ్నిమింధతే నరః అగ్నేవాజస్య గోమత ఈశానః సహసోజః అస్మేధేహి జాజవేదో మహిశ్రవః సయిధానో వధుష్కవిరగ్నిరేణేన్యో గిరా రేవదస్మభ్యం పూర్వణీగదీ క్షపోరాజన్నుదత్మనాగ్నేవస్తో ఋతోషసః సదిగ్వజంభరక్షసోజః ప్రతి ఆదే అగ్నిధీమహి ద్యుమంతం దేవాజనం యద్ధస్యాదే పనీయతే సమిద్ధీరయ్యవేదగ్రస్తోతర్భ్యాభర ఆదే అగ్నిరిదా హవిశుక్రస్య జ్యోతిరస్పదే సుశ్చంద్రదస్మ విశ్వదేహమ్యవాక్తుభ్యగంహోగస్తోతృభ్యాభర ఉభే దుశ్చంద్ర సర్పిషో దర్వే శ్రేణీరాసనే ఉద్రోణ ఉత్తమోర్యాముఖేణుతమదస్మదైరగ్యస్తోతృభ్యాభర అర్ణేతమద్యాస్వర్ణస్తో కృతున్న భద్రగం హృది స్పృశం ఋధ్యామాతమోహైః అథాహ్యగ్నేకృతోర్భద్రస్య దక్షస్య సాధోః రథేర్హృతస్య బృహతో బభూథ ఆభిష్టే అద్యగేర్భిర్గణంతోగ్నేచాశేమ రథే దివో నస్తనయంతి సుష్మాః
एभिर्नो अर्कैर्भवानो अर्वान् सुवर्णज्योतिः अग्ने विश्वेभिः सुमना अनेकैः अग्निगुम् होतारम् मन्येदास्पन्दम् वसो सोनगुम् सहसो जातवेदसम् विप्रन्न जातवेदसम् यवोर्ध्वयास्वद्धरो देवो देवाच्च कृपा घृतस्य बिभ्राट्यमनु शुक्रसोजस आयुक्मानस्य सर्पितः अग्ने त्वन्नो अन्तमः उदर्त्राता शिवो भवमरोच्छः तन्ताशोजिष्ठदेदिवः सुम्नाय नो नवीमहे सखिभ्यः मधुरग्निर्मधुश्रवाः हर्क्षानक्षद्युमत्तमो रयिन्दाः इन्द्राग्निभ्याम् द्वादयुजायुजायुजाघाराभ्याम् तेज सामर्थ्यसोक्तेभिस्तोमेभिश्चन्दोभिरय्यै पोषायुजदानाम् मध्यमस्थेजायमयात्तादयुजायुजायुजाम्बादुराय सत्यभ्रयन्ते मेघयन्ते वर्षयन्ते च पुणेकानामाय प्रजापतिना त्वा विश्वाभिर्देभिरुपदधामि सुगिरपरवर्णेण विष्टामनुष्या ोक्तारोज्ञर्वियत्तोस्यान्तामहम् प्रपद्येशा मे शर्म च मर्मजास्वसिद्यौरन्दरक्षम् ब्रह्मणा विष्टामरुदस्ते गोक्तारो वायुर्वियत्तोस्यान्तामहम् प्रपद्येशा मे शर्म च मर्मजास्तुद्यौरपराजितामृतेन विष्टादित्यास्ते गोक्तारस्योर्जोवियत्तोस्यान्तामहम् प्रपद्येशा मे शर्म च मर्मजास्तु बृहस्पतिस्त्वादालेन पृथिव्या पृष्ठेभ्योजष्पदेम् विश्वस्मै प्राणाय पानाय विश्वम् ज्योतिर्यच्छाग्निस्तेऽधिपतिर्विश्वकर्मा त्वासादयत्वन्तरिक्षस्य पृष्ठे ज्योतिष्पदेम् विश्वस्मै प्राणाय पानाय विश्वम् ज्योतिर्यच्छ वायस्तेऽधिपतिः प्रजापतिस्त्वादालेन दिवः पृष्ठे ज्योतिष्पदेम् विश्वस्मै प्राणाय पानाय विश्वम् ेष्ठीतेऽधिपति पुरोवातसनिरस्य भ्रसनिरति विद्युत्सनिरतिस्तनयत्वसनिरति वृष्टिसनिरस्यज्ञान्यति देवानामज्ञेयान्यति वायोर्यान्यति देवानाम्बायोजान्यस्यन्तरिक्षयान्यति त्वा विवस्पदे त्वा निवस्पा ज्योतिषादित्येभ्यस्त्वक्ते त्वा ऋजे त्वा भासे त्वा ज्योतिषे त्वायिशोदान् त्वायिषे योदान् त्वा एतिषि पयोदान् त्वा पयशिवच्चोदान् त्वा वर्तनिद्रविनोदान् त्वा द्रविणेतादया विजेदर्भिनाथेन ब्रह्मणातया देवतयाङ्गिरस्मद्ध्रुवासीत भोजस्कृतसि परिभस्कृतसि प्राच्यस्योद्भास्यन्तरिक्षतुलस्यन्तरिक्षसीता सुषदृश्येण सरसि गृध्रसरसि सुवर्ण नसरसि नाकसरसि पृथिव्यास्वाद्रविणेतादयान्यन्तरिक्षस्य त्वाद्रविणेतादयामि जिवस्वाद्रविणेतादयामि दिशान्त्वाद्रविणेतादयामि द्रविणोदान्त्वाद्रविणेतादयामि प्राणम् मे पाक्यपाणम् मे पाहिव्यानम् मे पाह्यायुम् मे पाहि विश्वायुम् मे पाहि सर्वायुम् मे पाह्यज्ञेयते परम् गृह्णामतावे हितगौरभावहे पाञ्चजन्ये स्वप्येऽध्यज्ञेया वा अया वाजे बाहो मा शब्दः सकरस्वमेकः अग्निना विश्वासात् सौर्येण स्मराक्तत्वा स देवदर्शभेण त्वष्टा यज्ञेन मघवान् दक्षिणया तु भर्गो मन्युना वृत्रः दौहाद्येन तनोधा अन्येन गज पृथिव्यातनोधर्भिरन्नादोपषट्कारेण अर्धः साम्नातनोपा विराजाज्योतिष्मान् ब्रह्मणादोमपा गोभिर्यज्ञम् दाधार क्षत्रेण मनुष्यानश्वेन ेण परिभोस्तपदानादिष्टः सूर्यः सन्तनोभिः
प्रजापतिर्मनसान्धोच्छेदो धाता दीक्षायागम् समिता भृत्याम् भूषातो भक्तयन्याम् वर्णमुपलब्धोऽधुनक्रीयमानो मित्रक्रीतश्रिविष्ट आसादितो नरन्धिरप्रोक्यमानोऽधिवजनागतः प्रजापतिप्रणीयमानोऽग्निराज्ञेऽध्वे बृहस्पतिराज्ञेऽध्याप्रणीयमान इन्द्रो हविद्धानेति निरासादितो विष्णुरुपावक्रिय णो सर्वोपोत्तो यमोऽभिषतो भूतपाधूयमानो वायः पूयमानो मित्रः क्षीरश्रेर्मन्थेदक्तुश्रेर्वैश्वदेवमुन्नेतो रुद्राहुतो वायुरावृत्तो निचक्षा प्रतिक्षातो भक्षागतपितृणा नाराशकुंसो सुदात्तस्सिन्धुरवमृतमप्रयान् समुद्रावगतस्तरिणः प्रप्लुतः सुवरुदुजङ्गतः कृत्तिका नक्षत्रमग्निर्देवताग्नेर्दस्थ प्रजापतेर्धातुस्वामश्चर्चे त्वा ऋजे त्वाग्ने त्वा भासे त्वा ज्योतिषे त्वा रोहिणे नक्षत्रम् प्रजापतिर्देवता मृगशीर्षम् नक्षत्रकम् सोमो देवता नक्षत्रकम् रुद्रो देवता पुनर्वसो नक्षत्रमधिर्देवता दिश्यो नक्षत्रम् बृहस्पतिर्देवता श्लेषा नक्षत्रकम् सर्पा देवता मघा नक्षत्रम् पितरो देवता फल्गुने नक्षत्रमर्यमा देवता फल्गुने नक्षत्रम् भगो देवता हस्तो नक्षत्रकम् दृशा देवता चित्रा नक्षत्रमिन्द्रो देवता स्वाते नक्षत्रम् वायुर्देवता विशाखे नक्षत्रमिन्द्राग्ने देवता नूराधा नक्षत्रम् मित्रो देवता रोहिणी नक्षत्रमिन्द्रो देवता विदतो नक्षत्रम् पितरो देवताक्षत्रमापो देवता शाढा नक्षत्रम् विश्वे देवा देवता सोणा नक्षत्रम् विष्णुर्देवता स्विष्ठा नक्षत्रम् वसवो देवता सदभिरन्नक्षत्रमिन्द्रो देवता प्रोष्ठपदा नक्षत्रमजयेकपा देवता प्रोष्ठपदा नक्षत्रमहिद्बुद्धयो देवता रेवती नक्षत्रम् पूषा देवता स्वयजौ नक्षत्रमश्विनौ देवता भरणीयर्नक्षत्रम् यमो देवता पूर्णा पश्चाद्यत्य देवा अदधुः मधुश्च माधवश्च वासन्तिका मृतो शुक्रश्च शुचिश्च ग्रेष्मा मृतो नभश्च नभस्यश्च वारिणिका मृतो इडश्चोर्जश्च शारदा मृतो तहश्च नहस्तश्च हैमन्तिका मृतो तपश्च तपस्तश्च दैशिरा मृतो अग्नेरन्तश्नेतो जगल्पेताञ्जावा पृथिवी कल्पन्ता मामवोषधे कल्पन्तामग्नयः प्रथन्ममज्जेच्छागतप्रदायेऽग्नयस्तमनसोऽन्तरा पृथिवी शैशिरावतो अभिकल्पमाना इन्द्रमिव देवा अभितम् विशन्तु संयच्च प्रदेताश्चाग्ने सोमस्य सूर्यस्योग्राज भीमाज पितृणायवस्येन्द्रस्य ध्रुवाज पृथिवी च देवस्रसमिकम् मरुता वरुणस्य क्षत्रे च धरित्रे च मित्रावर्णयोर्मित्रस्य धातु प्राचे च प्रदेशे च वसूनागम् रुद्राणामादित्यानाम् तेधिपदनस्ते ेणामृयम् तुतेयम् दुष्मायस्तनाद्वेषितम् भोजम् भेदधाविदहस्तस्य प्रमादिसहस्रस्य प्रतिमादिसहस्रस्य विमादिसहस्रस्योन्मादिदाहस्राजिदहस्राजत्ते मामे अग्नयिष्टकाधे नमश्चन्त्वेकादशतम् च सहस्रम् चायुतम् च नियुतम् च प्रियतम् चार्बुदम् चन्यर्बुदम् च समुद्रश्च मध्यम् चान्तश्च पदार्थश्चे मामे अग्नयिष्टकाधे नमस्सन्तु सहस्रमयधमक्षीयमानादस्थास्थत्ता वृथोऽधुनश्चुतो मधुश्चतमोर्जस्पतेष्वधाविने तामे अग्नयिष्टकाधे नमस्सन्तु विराजो नामका मधुधा अमुद्रामुष्मिल् लोके समिद्दिशा माधजानस्तु वर्मिन्मधो रथो माधवः पात्मस्माय अग्निर्देवो दुष्टरे दुरदाभ्यगिरम् क्षत्रगम् रक्षतु पात्मस्मान् रथन्तरगम् सामभिः पात्मस्माङ्गायत्री छन्दसाम् विश्वरूपा प्रपन्नाविष्ठया स्तोमो अह्नागम् समुद्रो वातयितमोदः पिबर्तो उग्रादिशामभिभो दर्वयोधाश्विः शुक्रे अहन्योजसीना
इन्द्राधिपतिः पिप्रधाततो लोकहिक्षत्रम् विश्वतो धारयेदम् विलहत्सामक्षत्रभद्वृद्धविष्प्रियम् दृष्टुभोजः सुभितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदम् वातेन सगरेण रक्षा प्राची दिशागुम् सहयसा इषस्पते विश्वे देवा प्रावृषान्नागुम् सुवर्वते इदम् क्षत्रम् दुष्टरभस्तोजो नाधृष्टगुम् रहस्यजगुम् रहस्पते मयि लोके तामन्विहदच्छके मजगत्येनम् भिक्ष्वावेदयामः विश्वे देवाः सत्तरसेन वर्त्यमिदम् क्षत्रगुम् रविलवादमुग्राम् धर्मे दिशाम् क्षत्रमिदम् दाधारोपस्थासानाम् मित्रमदस्तोजः पितावरुणा सरदाह्नाम् चिकित्रो अस्मै राष्ट्रायमहि शर्म यच्छदम् मयि राजेतावन्नधिमे मनेशानष्टुभासम्भृतम् वेद्यगुम् सह इदम् क्षत्रम् मित्रवदात्ततारमित्रावरुणारक्षतमाधिपत्यैः सम्राज्ञिसागुम् सहसाम् नेदहस्पत्यतुर्हे मन्त्वाविष्ठयाणः पिबर्तो अवस्युवाता बृहतेर्नुषक्वरेमयज्ञमवन्तुनोऽधुताधीः सुगर्वते सुदुघानः पयस्पदे दिशाम् देव्यवदनोऽधुताचेः त्वम् गोपाः पुरजेतो तपश्चा बृहस्पतेषाम्यायुम् शिवाचम् ऊर्ध्वा दिशागुम् रन्तिराजौषधीनागुम् संवत्सरेण सवितानो अह्नाः रेवत्सामादिच्छन्दा उच्छन्दो जातशत्रुस्यो नाम अस्तु स्तोमत्रयस्त्रिगुंशे भुवनस्य पत्नीश्वस्वद्वाते अभिनो गृणाहि घृतवते सवितराधिपत्ये प्रयस्वतेरन्तिराशानो अस्तु ध्रुवादिशाम् विष्णुपत्न्यघोरास्तेषानासहसो यामनोताः बृहस्पदम्बादयश्वोतवायः सन्धुवानावाता अभिनो गृणन्तु विष्टम्भो दिवो धरुणः पृथिव्या अस्ते चानाजगतो विष्णुपत्नी विश्वव्यता इषयन्ते सुभोदिः शिवानो अस्त्वदितिरुपस्थेः ऐश्वानरो न भूत्या पृष्ठो दिव्यनुभाद्यानुमतिरन्विदनुमते त्वङ्कयानश्चित्राहुभवको अद्ययुङ्क्ते ॐ नमस्ते रुद्रमन्यमुतो वैरवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या वैः शिवतमा शिवम् बभूवते धनुः शिवासरुद्या जातपदया नो रुद्रमृणया या ते रुद्रशिवातनोरघोरापापकाशिनी तया नस्तनुपासन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे शिवाङ्गिरक्षताङ्गुरुमाहिगुंसे पुरुषम् जगत् शिवेन प्रसात्त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमनासत् अध्यवोचदति भक्ता प्रथमो देव्योऽभिषग अहेकश्च सर्वाञ्जम्भयन् सर्वास्त्रयातु धान्यः असौयस्ताम्रो अर्णमुदभ्रः सुमङ्गलः हे जयमागुम् रुद्राभितो दुःखश्रुताः सहस्रतो वैशागुम् भेणयीमहे असौयो वसर्पजनीरग्रे वोऽभिलोहितः उदयनम् गोपा अदृशम् अदृशन्नुतहार्यः उदयनम् विश्वा भूतानि सुदृष्टामणयादिनः नमोऽस्तु नीलग्रीवायसहस्राक्षाय मेषुलेः अथो ये अस्य तत्त्वानोहन्तेभ्योकरम् नमः प्रथमम् जघन्वनस्तम्भयोरात्रियोर्जाम् याश्च देहस्तैरभः पराता भगवोप अपरत्यधनुत्वकम् सहस्राक्षसदेढुधे निषेपि शल्यानाम् मुखा शिवो नः सुमनाभव पिजन्धनः कपद्दिनो विशल्योपानभागुम् उत अनेशम् नस्येषव आभुरस्व निषङ्गसिः यादेः चर्मे शुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मायुधायानादताय धृष्टवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने परिरेधन्वनो हेतिरस्मान् गृणक्त विश्वतः
असोरेभिस्तवारे अस्मन्निषेहितम् नमो हिरण्यबाहवे सेनान्ये दिशाम् च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पदये नमो नमः सस्मिञ्जलायत्पृषेमदेवधीनाम् पदये नमो नमो बभृजाय विव्याधिनेन्नानाम् पदये नमो नमो हरिकेशायोपवीजने पुष्टानाम् पदये नमो नमो भवस्य हेत्ते जगताम् पदये नमो नमो रुद्राय ददामिने क्षेत्र पदये नमो नमः सूतायाहङ्कारवनानाम् पदये नमो नमो रोहिताय स्थपदये वृक्षाणाम् पदये नमो नमो मन्त्रिणे वारिताय कक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृताय उडधीनाम् पदये नमो नम उच्चये घोषायाक्रन्दय देवत्येनाम् पदये नमो नमः कृत्स्नवीताय धावदे गत्पदाम् पदये नमः नमः सहमानाय व्याधिनाम् व्याधिनीनाम् पदये नमो नमः ककुभाय निषङ्गिणेस्तेनाम् पदये नमो नमो निषङ्गिणगिषुधिमते तस्कराणाम् पदये नमो नमो वञ्चले परिवञ्चले स्थायूनाम् पदये नमो नमो निजेन वे परिचरायारण्यानाम् पदये नमो नमस्तृकामिभ्यो जिघागुंसद्भ्यामुष्टताम् पदये नमो नमो शिवभ्यो नक्तञ्चरभ्यः प्रकृन्तानाम् पदये नमो नम उष्टेषिणे गिरिचराय कुलुञ्चानाम् पदये नमो नम इषुमद्भ्यो धन्भाविभ्यश्च भो नमो नम आगन्धानेभ्यः प्रतिदधानेभ्यश्च भो नमो नम आयच्छद्भ्यो विसृजभ्यश्च भो नमो नमोश्चद्भ्यो विद्यभ्यश्च भो नमो नम आदि भ्यश्चजालेभ्यश्च भो नमो नमः स्वपद्भ्यो नाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्योऽष्टपतिभ्यश्च भो नमः नमः व्याधिनेभ्यो विभ्यन्तेभ्यश्च भो नमो नम उगणाभ्यस्तृगुंहदेभ्यश्च भो नमो नमो कृत्सेभ्यो कृत्सपदेभ्यश्च भो नमो नमो व्रातेभ्यो व्रातपदेभ्यश्च भो नमो नमो गणेभ्यो गणपदेभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रथिभ्यो रथय भ्यश्च भो नमो नमो रथेभ्यो रथपदेभ्यश्च भो नमो नमः सेनाभ्यः सेनाभिभ्यश्च भो नमो नमः क्षत्रभ्यः सङ्ग्रहेतुर्भ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यश्च भो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च भो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नम इषगृद्भ्यो धन्वगृद्भ्यश्च भो नमो नमो मृगयुभ्यश्वरिभ्य भो नमो नमः श्रभ्यश्वपदिभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपदये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कवर्तिने च द्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च दिव्यविष्टाय च नमो उत्तमाय चेतुमते च नमो ह्रस्वाय च वामनाय च नमो कृते च परिशीलते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः शुभे जाय च नमः शीघ्रियाय दशेभ्याय च नमः पूर्व्याय दावस्वन्याय च नमः स्रोतस्याय द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पौर्वजाय चापहजाय च नमो मध्यमाय चापगर्भाय च नमो जघन्याय च बुद्ध्याय च नमः स्वाभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमोर्वर्याय च खल्याय च नमः श्लोक्याय चापसान्याय च नमो ऋण्याय च कक्षाय च नमः श्रवाय च पदश्रवाय च नमः आशुदेनाय चासुरधाय च नमः शूराय चाभिन्दने च नमो वर्मिणे च वरोचिने च नमो दिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय हरण्याय च नमो धृष्णवे च प्रमसाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेष्मते च नमस्तेक्ष्णेदवेदायुधिने च नमस्वायुधाय च सुधर्मणे च नमस्कृत्याय च पक्षाय च नमः कार्त्याय च नेत्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च भक्त्याय च नमो वश्याय च ्याय च नमो वेद्याय च विद्युत्याय च नमो भात्याय च रेष्प्रियाय च नमो वास्तव्याय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयुषे च नमो वृक्षेभ्यो हरिकेशे नमस्ताराय नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयःकराय च नमः शिवाय च शिवतराय च नमस्तेर्थ्याय च कौल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च नाद्याय च नमः शस्याय च फेण्याय च नमः स्त्रियप्याय च प्रभात्याय च नम हिरण्याय च प्रवक्षाय च नमः किंशिलाय च क्षयणाय च नमः कपद्यते च पुरस्तय च नमो गोष्ठ्याय च कृत्याय च नमस्तव्याय च गेत्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदय्याय च निभेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चौनप्याय च नमः ऊर्याय च सूर्म्याय च नमः पर्ण्याय नमोपगुरमाणाय चाभिभ्यते च नमः खिदते च प्रखिदते च नमोभक्तिरिकेभ्यो देवानाभ्यो नमो विक्षीणकेभ्यो नमो विजृम्भत्येभ्यो नमः निर्भतेभ्यो नमः मेवत्येभ्यः द्रापे अन्धरस्पते दरिद्रन्नेन लोहिता एषाम् पुरुषाणामेषाम् पशूनाम् माभ्यर्मा रामो येषाम् किञ्चनामवत् याते रुद्रशिवासनो शिवा विश्वाः भेडजी शिवा रुद्रस्य भेडजी तजानामृजीवसे इमागम् रुद्राय तमसे कपर्दिनेः क्षयद्वीराय प्रभामहे मतिम् यथा न शमशद्विपदे चतुष्पदे विश्वम् पुष्पम् ग्रामे अस्मिन्ननातुरम् मृणानोरुद्रोदनामयस्कृतिक्षयद्वीराय नमसाविदेमते यच्छञ्जयोश्च मनुरायिने पिता तदस्यामतमरुद्रप्रणीतौ मानोभान्तमुदमानो अर्भगम् मानमुक्षन्तमुदमानमुक्षितम् मानवमधेः पितरम् मोदमातरम् प्रियामानस्तनवोरुद्रनेरिणः मानस्त्वकेतन हे मानः युजमानो गोषमानो अश्वेरिणः मीरान्मानोरुद्रभामितोऽवधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुतपूर्णे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिकदेव ब्रोच्युधानः शर्म यच्छद्विमर्हाः श्रीसुतरङ्गत्तसदहन्युवानम् मृगन्न भीममुपहत्रमुग्रम् मृणादिरुद्रेरुद्रस्तमानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतुर्मृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तक्षमेभ्यस्तोकायतनयाय मृणय मेषुष्णमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्तिम् वसानाचरपिनाकम् बिभ्रतागिः विगीर्धविलोहित नमस्ते अस्तु भगवः नमस्ते सहस्रकम् हेतजोऽन्यमस्तन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीदानो भगवः पराजीना मुखाकृधि सहस्राणि सहस्रतो ये रुद्राणि भूम्याः एकाकम् सहस्रजो जनेव धन्वानि तन्मधि अस्मिन्महत्यन्नवेन्दरिक्षे भवाधि नीलग्रीवाश्रीकण्ठाः सर्वाधाक्षमाधराः नीलग्रीवाश्रीकण्ठादिवकुम् रुद्रा उपश्रिताः
ये वृक्षेण तस्मिञ्जहाजेरग्रेभाविलोहिताः ये भूतानामधिपदयोषिखादक्कपर्दिनः ये अन्येन विभिध्यन्ति पात्रेण पिबतो जनान् ये पथाम् पशिरक्षयैलपदायङ्किधः ये तीर्थानि प्रजरन्ति धृतावन्तो निषङ्गिणः एतावन्तश्च भूयागुन्तश्च दिशो रुद्राविदस्थिरे तेषागुङ्गहस्रयो जने मधन्वानि तन्मते नमो रुद्रे भ्योयेऽन्तरिक्षे रे दिविरे सामन्तम् मातो वर्षमिषभस्ते प्रदेशेर्दशोऽर्दशोऽध्वास्ते भ्यो न हस्ते नो मिडयन्तु तेयम् दृष्टोयश्च नोष्टितम् भोजम् भेदधामि ॐ अस्मन्नोऽर्घ्यम् पर्वते शुश्रियाणाम् वाते पर्जन्ये वरुणस्य शुष्मे अभ्यमोषधेभ्यो वनस्पतिभ्योऽसि सम्भृतान् तान्यैतमोर्जम् धत्तमरुदः समृधानाः अस्मर्गस्ते क्षुतमन्ते सुकृच्छदयम् यस्मः समुद्रस्य त्वापाकजाग्ने परिव्ययामसि पामको अस्मभ्यगम् शिवो भव हिमस्य त्वा जरायुणाग्ने परिव्ययामसि पामको अस्मभ्यगम् शिवो भव उपज्वन्नुभवेन सेवत्तरन्नरेष्मा अग्ने पित्रोपामसि मण्डो गिताभिरागहिते मन्नो यज्ञम् पावकवर्णगम् शिवम् कृधि पावकाचितयन्त्याकृपा क्षामण्डुरुजमुषसो न भानुना तोर्वन्नया मन्ने च तस्य नो ऋण आयोघृणे न तदृषाणो अजरः अग्ने पावकरो निशा मन्द्रया देवजिह्वयाः आदेवानुमक्षियक्षिज तनः पावगते दिवाग्ने देवागम् इहावः उपयज्ञगम् हविश्च नः अपामिदन्ययनगम् समुद्रस्य निवेशनम् अन्यन्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगम् शिवो भव नमस्ते हरसे सोऽषे नमस्ते अस्मच्चिषे अन्यन्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगम् शिवो भव ऋषदेवणत्सुषदेवद्वनसदेवद्वरिहिषदेवत्सुवर्विदेवट् ये देवा देवानाः यज्ञिजा यज्ञिजानागम् संवत्सरेण मम भानमासरे अहुतारो हविषो यज्ञे अस्मिन् स्वयम् जुहद्धम् मधुरो हृतस्य ये देवा देवेष्वधिदेवत्वमायजये ब्रह्मणः पुरयेतारो अस्य येभ्यो नत्ते मम देधामकिञ्जनते दिवो न पृथिव्याधिसृषो प्राणदा अपानदाव्यानदाश्चक्षुर्दावच्चोदापरिबोदाः अन्यन्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगम् शिवो भव अग्न्यस्तिग्मेन शोचिनायगम् सद्विष्पन्यत्रिणम् अग्न्यन्नावगुंसते रयम् सैनानीकेन तु विदत्र अस्मे यष्टा देवायुष्ट स्वस्ति अदब्धो गोपा उदरः परस्पाग्ने द्युमधुरेवद्विः यजिमा विश्वा भुवनानि जुह्वदृषिर्होता विषसादा पिता नः स आशिषा द्रविणमिच्छमानः परमच्छदो वर आविवेश विश्वकर्मा मनसा यद्विहाया धाता विधाता परमोद सन्दृक् तेषामिष्टानि समिषा मदन्ति यत्र सप्तऋषीन् परेकमाहुः यो नः पिता जनिता यो विधाता यो नः सतो अभ्यासज्जान यो देवानान्नामधायेक एव तगुंसम् प्रश्नम् भुवनायन्त्यन्या तायम् तद्रविणगुंसमस्मार्षयः पूर्वेतरितारो न भूना असोर्तासोर्तारजसोऽभिमाने ये भूतानि समगृह्वन्निमानि न तम् विदाथयितम् जजानान्यम् युष्माकमन्तरम् भवादि
नेहारेण प्रावृता जल्प्याजा सुदृमौस्थता दश्चरन्ति परो दिवा परगेना पृथिव्या परो देवेभिरसुरे गुहायत गर्भम् प्रथमम् दध्रापो यत्तदेवाः समगच्छन्त विश्वे गर्भम् प्रथमम् दध्रापो यत्तदेवाः समगच्छन्त विश्वे अजस्य नाभावर्धेकमर्पितम् यस्मिन्निदम् विश्वम् भुवनमधिश्रितम् विश्वकर्माष्टदेवादिर्गन्धर्वो अभवद्वितीयः तृतीयः पिता जनितौषधीनामपाङ्गर्भम् व्यदधात्पुरुता चक्षुषः पितामनसाधिधीरो घृतमेने अजनन्नन्नमाने यदेदन्ता अददृगृह्हन्त पूर्व आदिद्या वा पृथिवी अप्रथेता विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तपुत विश्वतस्पात् सम्बाहुभ्याम् नवति सम्पदत्रयेभ्या वा पृथिवी जनयन् देव एकः युज्यस्मिदासीदधिष्ठानमारम्भणम् कथमश्चित्किमासीत् यदि भूमिम् जनयन् विश्वकर्मा विद्यामोन्महिना विश्वचक्षाः यज्ञस्विद्वनङ्गमुसवृक्षासीद्यतोऽद्या वा पृथिवी निष्ठदक्षुः महेशिनो मनसा पृच्छते ऋतद्यदर्थ्यभुवनानि धारयन् याते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्मुते मा शिक्षासखिभ्यो हविषस्वधाव स्वयं यजस्वतनुमञ्जुषाणः वाजस्पतिम् विश्वकर्माणमूतयेव नो युजम् वाज अद्याहुवेम समाने तिष्ठा हवनानि जोषते विश्वशम्भोरवसे साधुकर्मा विश्वकर्मण हविषा वावधान स्वयं यजस्वतनुरञ्जुषाणः मुख्यम् पन्ये अभितः सपत्ना इहास्माकम् मघवा सूरिरस्तु विश्वकर्मण हविषावर्धनेन त्रातारमिन्द्रमकृणोरवभ्यम् तस्मै विषः समनमन्दपूर्वेरयमुग्रो विहव्यो यथा सत् समुद्राय वयुनाय सिन्धूनाम् पतये नमः नदीनागुम् सर्वासाम् पित्रेषु हुता विश्वकर्मणे विश्वाहामर्त्यगुम् हविः उदेनमुत्तरान्नयाग्नेहृदेनाहुता रायस्पोषेण सगुम् स च प्रजया च धनेन च इन्द्रेवम् प्रतरान् कृषि स जातानामसद्वशी समेनम् वर्चसा सु च देवेभ्यो भागधा असत् यस्य कुर्मा हविर्गृहेणमग्ने वर्धया त्वम् तस्मै देवाधिब्रवह्नयम् च ब्रह्मणस्पतिः उदुत्वा विश्वे देवाग्ने भरन्तु चित्तिभिः स न भव शिवतमः सुप्रतीको विभावसुः पञ्चदिशो देवेर्यज्ञमवन्तु देवीरपामतिम् दुर्मतिम् बाधमानाः रायस्पोषे यज्ञपतिमा भजन्तीः रायस्पोषे अधियज्ञो अस्थात् समिद्धे अग्नावधिमा महानः उक्षवत्रयेज्ञोगभेतस्तप्तम् घर्मम् परिगृह्या यजन्त ऊर्जायद्यज्ञमसमन्तदेवादेव्यायक्षत्रेजोष्ट्रे देवश्रीमनाः शतपयाः परिगृह्य देवायज्ञमायन् सूर्यरश्मिरहरिकेशः पुरस्तात् सविताज्यो निरुदयागुम् अजस्रम् तस्य भूषाः प्रथमय्यादिदेवः सम्पश्यन् विश्वा भुवनानि गोपाः देवा देवेभ्यो अध्वर्यन्तो अस्थर्वेतकम् समित्रे समिता यजध्यै तुरीयो यज्ञो यत्र हव्यमे निरतः पावका आशिषो नोजुषन्ताम् विमानयेष दिवो मध्यास्तावप्रियान् रोदसी अन्तरिक्षम् स विश्वाचेरभिजष्टे घृताचेरन्तरा पूर्वमपरम् च केतुम् उक्षादमग्नोऽर्णस्य पर्णः पूर्वस्य योनिम् विदुराविवेश मध्ये यो लिखितः पृष्ठिलस्वामिदक्रमेण पात्यनौ इन्द्रम् विश्वाविर्वधन् समुद्रव्य च सङ्गिरः रथेतमगौ रथीनाम् वाजानागुम् सत्पतिम् पतिम्
सुम्नो यज्ञो देवागुमाजवक्षद्यक्षदग्निर्देव देवागुमाजवक्षद वाजस्यमा प्रथमेनो राजेनोदग्रहेत् अथा सुभद्रागुमिन्द्रो मे निग्राभेणाथ रागुम्भकः रुद्राभम् च निग्राभम् च ब्रह्म देवावेवृथन् अथा सुभद्रानिन्द्राग्नेमे विशोचेनान्व्यस्यताम् आशुशिषाणामिषभो न यद्मो घना घनः क्षोभनश्चर्षणीनाम् सङ्क्रन्दनानि मिषरेकवेदश्रतकम् सेन अजयत्सागमिन्द्रः सङ्क्रन्दनेनानि मिषेण जिष्णुना युत्कारेण दुश्चवनेन धिष्णुना अजिन्द्रेण जयेन तत्सहद्भञ्जुधो नरयिषु हस्तेन वृष्णाः सैषुहस्तैः सनिषङ्गिभिर्वशेषग्रस्रष्टादयिष इन्द्रो गणेन सोमपापाहुसभ्योद्बृधन्वा प्रतिहिताभिरष्टाः बृहस्पते परिजीयार्थेण रक्षोहामित्रागम् अपबाधमानः प्रभञ्जान् सेनाः प्रमृणायुधायन्नस्माकमेऽध्यवितारथानाम् गोत्रभिदम् गोविदम् वज्रबाहुञ्जयन्तमज्म प्रमणम् तमोजसा इमगुन्दजातायुमेरभविन्द्रगुम् सखायो रसगुणभद्धम् बलविज्ञायस्थविरः प्रवीरः सहस्वानुभागे सह मान उग्रः अभिवीर अभिधत्वादुहो जानेत्रमिन्द्ररथमानिष्ठ गोविद अभिगोत्राणि सहसा गाहमानो दायो वीरः शतमन्यरिन्द्रः दुश्यवनप्रदनाचारयद्यास्माकम् सेना अवधप्रयत्सो इन्द्रासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरगेत सोमः देवसेनानामभिषञ्जलीनाञ्जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतागुम् शब्ध उग्रम् महामनसाम् भुवनच्यवानाम् घोषो देवानाम् जयतामुदस्थात् अस्माकमिन्द्रस्तमुदेषध्वजेष्वस्माकम् यायुषवस्ताजयन्तो अस्माकम् वीरा उत्तरे भवन्तस्मानुदेवा अवताहवेषु उद्धरणे मघवन्नायुधान्युत्सत्त्वनाम् मामकामाम् महागुंसे रुद्रद्रहम् वाजिनाम् वाजिनान्यग्रथानाम् जयतामेतु घोषः उपप्रेतदेवतानरस्थिरावः सन्तु बाहवः इन्द्रावश्रम यक्षत्वनाधिष्या यथा तथा अवशिष्टा परापदशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमेषाम् कञ्चनोच्छिषः धर्माय कर्मभिश्चालयामि सोमस्ता राजामृतेनाभिवस्ताम् पुरार्वरीयो वरिवस्ते अस्तु जयन्तम् त्वामनुमदन्तु देवाः क्षत्रबाणाः सम्पदन्ति कुमारादिशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः धर्म यच्छतु प्रागेव प्रतिसम्प्रेहि विद्वानग्नेरग्ने पुरो अग्निर्भवेः विश्वासादेद्यामाविभाख्योऽर्जन्नादेहद्युष्पदे क्रमभ्रमग्निनागमुख्यगम् हस्तेषु बिभ्रदः दिवः पृष्ठगम् सुमर्गत्वा मिश्रा देवेभिराध्वम् पृथिव्या अहमुदन्तरिक्षमारुहमन्तरिक्षाद्दिवमारुहम् दिवो नागस्य पृष्ठात् सुवर्गोदिरगामहम् सुवर्यन्तो नापेक्षन्दाद्व्यागुंरोहम् निरोदधि यज्ञे विश्वतो धारकुम् सुविद्वागुम् सोऽपिते निरे अग्ने प्रेहि प्रथमो देवयताम् चक्षुर्देवानामुदमर्त्यानाम् यक्षमाणा भृगुभिः सजोषाः सुवर्यन्तविदमाना स्वस्ति नक्तोषा सा समनसा विलोपे धापयते शिशुमेकम् समेचि जावाक्षामा ऋक्मो अन्तर्विभाजदेवाग्निन्धारयन्द्रविनोदाः अग्नेसहस्राक्षसतमोर्धम् छतन्तेः प्राणाः सहस्रमपानाः प्रपुंसा हस्तस्य रायणीशिषे तस्मै देविधे मवाजाय स्वाहा
सुवर्णादिगरुत्मान् पृथिव्यायुंसेत पृष्ठे पृथिव्यासेत भासान्तरिक्षमापणद्योतिषाजमुत्तभानतेजसादिशौद्रगुम्हा आजुह्वानः सुप्रदेकः पुरस्तादग्ने स्वायो निमासीत साध्या अस्मिन् सशस्थे अभ्युत्तरस्मिन् विश्वे देवा इदमानश्चसीदत ेद्धोरग्नेरो नोजस्त्रया सूर्म्याय विष्ठा पागुंसस्वन्धमुपयम् दिवाजाः विधेम देव रमे जन्मन्नग्ने विधेमस्तोमेरवरे सधस्थे यस्माद्योने हृदायथायचेतम् व्रत्ते हवेगुञ्जजुहुरे सविद्धे तागुंसवितुर्वरेण्यश्चित्रामाहम् वृणे सुमतिम् विश्वजन्याम् यामस्य कण्वादुहक्रवीणागुम् सहस्रधाराम् पयसा महीङ्गाम् सप्तते अग्ने समिधः सप्तजित्वाः सप्तहृदयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयो नेनापणस्वाघृतेन ईदृञ्चान्यादृञ्चैतादृञ्च प्रतिदृञ्चमिदश्च संमितश्च तभराः शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिष्माकश्च सत्यश्च तपाश्चात्यगुम्हाः ऋतजिच्च सत्यजिच्च सेनजिच्च सुषेणश्चान्त्यमित्रश्च दूरेण मित्रश्च गणः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधर्ता च विधारयः ईदृक्षाधयेतादृक्षाध भूषुणः सदृक्षाध प्रतिसदृक्षाधयेतना निदाधश्च संविदाधश्च न भूतये स भरतो मरुतो यज्ञे अस्मिन्निन्द्रम् दैवेर्विशो मरुतोऽनुवर्त्मानो यथेन्द्रम् दैवेर्विशो मरुतोऽनुवर्त्मान एवमिमिङ्गिरमानम् दैवेश्वविशो मानुषेश्चानुवर्त्माना भवन्तो जीमोदस्येव भवयप्रतीकम् यद्वर्मीयादिसमतामुपस्थे अनाविद्धया धनुवादयत्तगुम् दत्त्वा वर्मणामहिमापि पर्तो धन्वनागा धन्वनाजुञ्जयेम धन्वना देव्राः समदोजयेम धनुशत्रोरपकामम् कृणोति धन्वना सर्वाः प्रतिशोजयेम भक्ष्यन्ति वेदागमेगन्ति कर्णम् प्रियगुम् सखायम् परिषस्व जाना योषे वशङ्क्ते विचतादिधन्वञ्चायगुंसमने पारयन्ति ते आचरन्ति समने वयोषा मातेव पुत्रम् विभृतामुपस्थे अपशत्रोरे विद्यतागुंसम् विदाने आर्ते इमे विस्फुरन्ति अमित्रान् बह्वीनाम् पिता बहुरस्य पुत्रश्चिश्चाकृणोति समनामगत्या इषुभिस्सङ्गाः पृतनाश्च सर्वाः पृष्ठेणिनद्धो जयति प्रसूतः तिष्ठन्नयति वायिनः पुरो यत्र यत्र कामयते सुषारथि अभीषूनाम् महिमानम् पनाय दमनः पश्चादवयच्छन्ति रश्मयः एव्रान् घोषान् कृण्वते वृषपाणयोस्मारथेभिः सह वाजयन्तः अवक्रामन्तः प्रवदेरमित्रान् क्षिणन्ति शत्रोगुणनपव्ययन्तः रथवाहनगुम् हविरस्य नाम यत्रायुधन्निहितमस्य वर्म तत्रारथमुपशग्मगुंसदेम विश्वाः वयगुंसुमनस्य मानाः स्वादुषगुंसदः पितरो वयोधा कृच्छः शक्तिवन्तो गभीराः युषुमनामुर्ध्राः सतो वीरा उरवाभ्रातसाः ब्राह्मणादः पितरः सौम्यादः शिवेनाद्यावा पृथिवी अनेहसाः पूषाणः पादुरितादृतावृधो रक्षामाकर्णो अथजगुंसदीशत स्वर्णम् वस्ते मृगो अस्यादन्तो गोभिः सन्नद्धापदति प्रसूता यत्राणरस्सम् च विजद्रवन्ति तत्रास्मभ्यमिषवः शर्म यगुंसन् यजेते परिवृन्धिनोऽस्मा भवतु नस्तनोः सोमाधिब्रवेतुमोदिति शर्म यच्छतु आजङ्घन्ति सान्वेषाम् जघनागुम् उपजिघ्नते अश्वाजनि प्रचेतसोऽस्मान् समत्सुचोदय अहिरिव भोगैः परियेति बाहुञ्जाया हेतुम् परिबाधमानः
अस्तघ्ना विश्वा वैराणि विद्वान् पुमान् पुमागुम् सम्परिपाद विश्वतः वनस्पते वेद्वम् गोरिभोजा अस्मत्सखा प्रदर्णः सुवीरः गोभिः सन्नद्ध अधिवीडयस्वास्थाता ते जयतु जेत्वानि पृथिव्या पर्योज उद्भृतम् वनस्पतिभ्यः पर्यावृतगुंसः अपामोज्वानम् परिगोभिरावृतमिन्द्रस्य वज्रगुम् हविरार्थय्यज इन्द्रस्य वज्रो मरुतामनीकम् मित्रस्य गर्भो वरुणस्य नाभिः सेवान्नो हव्यजाञ्जुषाणो देवरथप्रतिहव्यागृभाय उपश्वासय पृथिवीमुदद्याम् पुरुत्रादे मनुताम् तिष्ठितम् जगत् स्वतन्त्रभेदयोरिन्द्रेण देवेर्दूराद्दवीयो अपसेधशत्रून् आक्रन्दय मनमोजो न आधानिष्टनिहितुरिता बाधमानः अपप्रोचतुन्दुभेदुच्छुनागुम् इदरिन्द्रस्य मुष्टिरसि वीणयस्व आमूरज प्रत्यावर्तयेमाक्येतुमद्दुन्दुभिर्वावदीति समश्वर्णाश्चरन्ति नो नरोऽस्माकमिन्द्रथिनोजयन्तु यदक्रन्दः प्रथमम् जायमान उद्यान् समुद्रादुदपापुरेजात् शेनस्य पक्षा हरिणस्य बाहो उपस्तुत्यम् महिजातम् ते अर्वन् यमेण दत्तम् तृतयेण मायुनगेन्द्रयेण प्रथमो अध्यतिष्ठत् गन्धर्व अस्य रचनामगर्भ्राम् सूरादस्त्वम् वसवो निरदष्ट असि यमो अस्यादित्यो अर्वन्नसि त्रितो गुह्येन व्रतेन असि सोमेन समया विवृत्त आहुस्ते त्रीणि दिविबन्धनानि त्रीणि आहुद्दिविबन्धनानि त्रेण्यप्सुत्रेण्यन्तः समुद्रे उदेव मे वरुणश्चान् सर्वनयत्रात् आहुः परमञ्जलितम् इमा देवायन्नवमार्जनानीमाशफालागुम् सनितुर्निधानाः अत्रा ते भद्रादशना अपश्यमतस्यभिरक्षन्ति गोपाः आत्मानम् ते मनसा राधजानामवो दिवापर्यन्तम् पतङ्गम् शिरो अवश्यम् पतिभिस्तुकेभिरेणुभिर्देहमानम् पदत्रे अत्रा ते रूपमुक्तममपश्यन् विजीषमाणविषापदेगोः यदा ते मर्तो अनुभोगमानलादिग्रतिष्ठवोषधीरजीकः अनुत्वारसो अनुवर्यो अर्वन्नगावोनुभगः कणीनाः अनुव्रातासस्तव लक्ष्यमे यरणुदेवामुले वीर्यन्ते हिरण्यसिंहोजो अस्य पादामनोज बाहवर इन्द्र आसीत् देवायुरस्य हविरद्यमायनयो अर्वन्तम् प्रथमो अध्यतिष्ठत् ईर्मान्तारस्य निगमध्यमासस्य गुंशूरणासो दिव्यासो अत्याः अगुंसाय वश्रेणिशोयदन्ते यदाक्षुषुर्दिव्यमज्ञवश्वाः तव शरीरम् पदयुष्मर्वम् तव चित्तम् वादय बद्धजीवान् तव शृङ्गानि विष्ठिता पुरुत्रारण्येर्भुरालाचरन्ति उपप्रागाक्षसनम् वाज्यर्वादेवद्रीता मनसा देद्यानः अजः पुरोणीयतेनाभिरस्यानुपश्चात्कवयोयन्ति रेभाः कुमप्रागात्वरमय्यत्सशस्तमर्वागुम् अक्षापितरम् मातरम् च अद्यादेवाञ्जिष्टतमो हि गम्यास्ते राशुषेवार्याणि मानो मित्रो वरुणो अर्यमायुरिन्द्रलभुक्षा मरुतः परिख्यन् यद्वाजिनो देवजातस्य सप्ते त्वमक्षामो विदथे वीर्याणि यन्निर्निजारेक्षसात् प्रावृतस्य रातिम् गृहीताम् मुखतो नयन्ति सुप्राणयो मेऽम्यद्विश्वरो मयिन्द्रापोष्णा प्रियमप्येदिपाथः एषच्छागः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः अभिप्रियम् यत्तु रोडाशमर्वदात्मष्टेकेन गुंसौ श्रवसाय जन्मति यद्धविष्यमृतसो देवयानम् निर्मानुषाः पर्यश्वन्नयन्ति अत्रा गोष्णः प्रथमो भागयेत् यज्ञम् देवेभ्यः प्रतिवेदयन् नजः होताद्भर्युरावया अग्निमिन्धोऽग्रावग्राभ उदशग्रस्तादविप्रः तेन यज्ञेन स्मरम् कृतेन स्पृष्टेन वक्षणावृणध्वम्
योपव्रस्ता उदयोपवाहाश्चालये अश्वयोपाय रक्षति एतार्वदे पजनकम् संभरन्त्युतो तेषामभिगोर्दन्नयन्वतो उपप्रागात् सुमन्मेधायमन्मदेवानामाशा उपवेतपृष्ठः अन्वेनम् विप्रार्हयो मदन्ति देवानाम् पुष्टे जगर्मासुबन्धम् यद्वाजिलोदामचन्दानमर्वतो गाशीर्षण्यानदनारज्जुरस्य यद्वाघास्य प्रभृतमास्ते तृणगम् सर्वाता ते अपि देवेश्वस्तु यदश्वस्य क्रविशो मक्षिकाशयद्वास्वरौ स्वजितौ रिक्तमस्ति यद्धस्तयोस्वमितुर्यन्नखेषु सर्वाता ते अपि देवेश्वस्तु यतो मध्यमुदरस्यापवादय आमस्य क्रविशो गन्धो अस्ति सुकृतादच्छमितार कृण्वन्तु तमेधकम् शतपाकम् पचन्तु यत्ते गात्रादग्निना वक्ष्यमानादभिशोनन्निहतस्यावधावति मादद्भोम्यामाश्रणन्माग्नेषु देवेभ्यस्तु द्विषद्भ्यो रातमस्तु ये वाजिनम् परिपश्यन्ति पक्वञ्जलीमाहस्वरभर्नर्हयति ये चार्वतो मागम् स भिक्षामुपासतमुतो तेषामभिगोर्दन्नयिन्वतो यन्नेक्षणम् मागस्पजन्या मुखायाया पात्राणि योष्ण आसेदनानि ओष्मन्या विधाना च रोणामङ्कास्योनाः परिभोषन्त्यश्मम् विक्रमणम् निशलनम् विवर्तनम् यच्च पड्वीशमर्वदः यच्च भवो यच्च घासम् जघासर्वाता च अपि देवेश्वस्तु मा त्वाग्यर्थनेद्धोमगन्धर्मोखाभ्राजन्त्यभिलिक्तजग्निः इष्टम् वेदमभिगोत्तम् वषट्कृतम् तम् देवासः प्रतिगर्भन्त्यश्वम् यदश्वायमासमुपस्कृणन्त्यधीवासय्याहिरण्यान्यस्मै सन्दानमर्वन्तम् वड्वीशम् प्रिया देवेश्वायामयन्ति यत्ते सा देवः सा सोकृतस्य वाष्णया वा कषया वा ततोदा सुदेवता हविषाध्वरेण सर्वाता ते ब्रह्मणा सूदयामि चतुर्थिकंशद्वाजिनो देवबन्धोर्वम् क्रीरश्वस्य स्फुजतिः समेति अच्छिद्रागात्रा वयनाग्रणोदपरुष्परुणभुष्याविशस्ता एकस्पष्टरश्वस्याविशस्ता द्वायन्तारा भवदस्तसर्तुः ज्ञानेगात्राणाम् दुःखाग्रणो विधातापिण्डानाम् प्रजुहोम्यग्नौ मा त्वा तवत्प्रिय आत्मा प्रियङ्कम् वा स्वधिस्तनुभाषिष्ठिपत्ते मा ते गृद्धर्विशस्तादिघागच्छिद्राघात्राण्यसि नामिथोकः न वा उपेतन्मियते नरिष्यति देवागुञ्जिने चतुभिस्तृकेभिः हरितेयम् चापृषते अभोदामास्थाद्वाजे धुरिराधुभस्य सुगव्यम् न वाजे स्वश्रियम् पुपुंसः पुत्रागम् उत विश्वापुषगम् रयम् अनागास्तन्नादिक्षणादक्षत्रम् न अश्वमनतागम् हविष्मान् ॐ अग्नाविष्णो सजोषसेवावर्धन्तु भाङ्गिरः युम्नेर्वायभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रजतिश्च मे धीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे शुश्च मे चित्तम् च महाधीतम् च मे वाक्य मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे चक्षश्च मे मलम् च मपोजश्च मे सहश्च महायुश्च मे जरा च महात्मा मे तनोश्च मे कर्मज मे मर्मज मे गालज मे स्थालज मे परोगंषज मे शरीरालज मे ज्येष्ठम् च महाधिपत्यम् च मे मन्यश्च मे भामश्च मे मश्च मेऽम्भश्च मे जयमाज मे महिमाज मे महिमाज मे प्रथिमाज मे पष्माज मे द्राभियाज मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धाज मे जगच्च मे धनम् च मे वशश्च मे त्रिश्च मे क्रीडाज मे मोदश्च मे जातम् च मे जनिष्यमानम् च मे सोक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्धश्च मे गुप्तम् च मे गुप्तश्च मे मतिश्च मे सुमतिश्च मे स
सञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे लोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताज मे धर्ताज मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे धीरञ्च मे लयश्च मृदञ्च मे मृदञ्च मे यक्ष्मञ्च मे नाम यक्ष मे जीवादश्च मे दीर्घायुक्तञ्च मे न मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुखिनञ्च मे ऊर्ध मे सोनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुर मे सुग्धिश्च मे सुकेतश्च मे घृतिश्च मे वृष्टिश्च मे जयित्रञ्च माहोद्भिर्जञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णञ्च मे पूर्णरञ्च मे कृतिश्च मे गोयवाश्च मे क्षुच्च मे ब्रीहयश्च मे यवाश्च मे माझाश्च मे निलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नवश्च मे श्यामाकाश्च मे दीवाराश्च मे अश्वाज मे मृत्तिकाज मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे प्रभुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च महामश्च मे वेरुधश्च मवोषधयश्च मे कृष्टवच्छञ्च मे कृष्टवच्छञ्च मे ग्राम्याश्च मे पदवारण्याश्च यज्ञेन कल्पन्ताम् मित्तञ्च मे मित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुज मे वसुश्च मे कर्म च मे ष्ट मे रक्षश्च मयेवश्च मयिदिष्ट मे गतिष्ठ मे अग्निश्च मयिन्द्रश्च मे सोमश्च मयिन्द्रश्च मे सविता च मयिन्द्रश्च मे सरस्पते च मयिन्द्रश्च मे पूषा च मयिन्द्रश्च मे बृहस्पतिश्च मयिन्द्रश्च मे मित्रश्च मयिन्द्रश्च मे वरुणश्च मयिन्द्रश्च मे त्वष्टा च मयिन्द्रश्च मे धाता च मयिन्द्रश्च मे विष्णुश्च मयिन्द्रश्च मे श्विनौ च मयिन्द्रश्च मे मरुदश्च मयिन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मयिन्द्रश्च मे अन्तरिक्षम् च मयिन्द्रश्च मे यौश्च मयिन्द्रश्च मे निजश्च मयिन्द्रश्च मे मूर्धा च मयिन्द्रश्च मे प्रजापतिश्च मयिन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे राभ्यश्च मेऽधिपतिश्च मौभागुंशुश्च मे अन्तर्यामश्च माहेन्द्रवायवश्च मे नैत्रावरुणश्च माश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मधुर्ग्रहाश्च मे निग्राह्याश्च महेन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्पदीयाश्च मे माहेन्द्रश्च आदित्यश्च मे रावित्रश्च मे धारस्पदश्च मे औष्णश्च मे भात्रे मदश्च मे हारियोजनश्च मे इद्भश्च मे बलिभिश्च मे वेदिश्च मे सृष्ट्याश्च मे सुतश्च मे जमदाश्च मे घ्रावाणश्च मे सर्वश्च मौ परमाश्च मे धिजवने च मे द्रोणकलशश्च मे वायव्याय च मे भूतभृक्त माधवलीयश्च माज्ञेभ्यञ्च मे वृद्धानञ्च मे गृहाश्च मे ततश्च मे पुरोणाधाश्च मे प्रजदाश्च मे बभृतश्च मे स्वगाधारश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सौर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे निधिश्च मे दिजश्च मे द्यौश्च मे शक्वरीरङ्गुलयोजश्च मे यज्ञेन कम्पन्तामृत्य मे राम च मे सोमश्च मे इजश्च मे दीक्षा च मे तमश्च मरुदश्च मे प्रदञ्च मे अहोरात्रयो दृष्ट्या बृहत्प्रदं तये च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रविष्ट मे प्रवीत मे नित्यवाच्य मे नित्यौहीत मे मञ्जाविश्च मे मञ्जावीत मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्य मे दुर्यौहीत मे पष्ठवाच्य मे पष्ठौहीत मुक्षा च मे वशा च मृढवच्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च महायुर्येन गम्पदाम् दानो यज्ञेन गम्पदामपानो यज्ञेन गम्पदाम् ज्ञानो यज्ञेन गम्पदा चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनोयज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चज मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्त
सप्तदशज मे नवदशज मयेकविगोधरिश्च मे त्रयाविगुन्धरिश्च मे पञ्चविगोधरिश्च मे सप्तविगोधरिश्च मे नवविगोधरिश्च मयेकत्रिगोधश्च मे त्रयस्त्रिगोधश्च मे त्रयस्तश्च मे अष्टौ च मे द्वादशज मे षोडशज मे विगुंसरिश्च मे चतुर्विगुंसरिश्च मे अष्टाविगुंसरिश्च मे द्वात्रिगुंसच्च मे षत्रिगुंसच्च मे चत्वारिगुंसच्च मे चतुश्चत्वारिगुंसच्च मे अष्टाचत्वारिगुंसच्च मे वाजश्च प्रथमश्चाभिधश्च कृतश्च सुवस्त्रमोऽर्धाजव्यस्त्यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च वाजो नः सप्त प्रतिषष्ठिरस्रो वापरावदः वाजो न विश्वे देवेऽर्धनधाना विहावतो विश्वे अद्य मरुतो विश्वभूते विश्वे भवन्तज्ञयः समिद्धाः विश्वे नो देवावसागमन्तु विश्वमस्तद्रविणम् वाजो अस्मे वाजस्य प्रथमम् देवार्थैर्ज्ञातायन्यैः अग्निरिन्द्रो बृहस्पतिर्मरुतः स्वामपीतये वाजे वाजेवदवाजिनो नोधनेष विप्राहृदारज्ञाः अस्य मध्वप्युपदमादयध्वम् दृत्तायादपथिभिर्देवयानैः वाजः पुरस्तादुदमध्यतो नो वाजो देवागो हृदभिः कल्पयादि वाजस्य हि प्रथमोऽन्न मे विश्वा आशा वाजपजर्भवेयम् अयः पृथिव्याम् पयमोषधेनुपयो दिव्यन्तरिक्षेपयोधाम् पयस्पदेः प्रतिसन्तु मह्यम् संवासजामिपयसा कृतेन संवासजाम्यमवोषधीभिः सोऽहम् वाजगुंसनेयमग्ने न तोषा सा समनसा विलोपे धापयेते शिशुमेकगुंसमेति यामाक्षामा रुक्मा अन्तर्विभाजदेवाज्ञम् धारयन्त विनोदाः समुद्रोऽभस्तानाद्रदानः शम्भोर्मयोभोरभिमावाहिस्वाहामारुतोऽज मरुताङ्गनः शम्भोर्मयोभोरभिमावाहिस्वाहास्वान् शम्भोर्मयोभोरभिमावाहिस्वाहा अग्नेयनज्ञशवदाभिजेन दिव्यवर्णम् वयसा बृहन्तम् तेन वयम् पदेम ग्रद्धस्य विष्टपगुंसुवोर्भानाधिनाग उत्तमे योगे पक्षावचरोपधत्रिणो याभ्यागुम् रक्षागस्य पहग्रस्यग्ने काभ्याम् पदयमसुकृतामलोकयत्र प्रथमजाये पुराणाः चिदसमग्रया निरन्तर्दक्षस्येन हिरण्यपक्षस्य गुणाभरण्यम् महान् ध्रुवानिषत्तः नमस्ते अस्तु मामाहिगुंसेर्विश्वस्य मोर्धन्नश्रुतः समुद्रे ते हृदयमन्तरा यद्या वा पृथिवी भुवनेष्वर्पिते रुद्रादत्तो दशिम्भिन्द दिवः पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नावृष्ट्या वद दिवोमोर्धाय पृथिव्यानाभिरोर्घपामोषधीनाम् विश्वाय शर्म सप्रधानमस्पथे एतदृशयस्तपदा सत्तमाधेन्धानाज्ञयोगवराभरन्तः तस्मिन्नहम् निदधे नागे अग्निमेतय्यमाहुर्मनवस्तेर्नवलिङ्गम् अहम् पत्नीभिरणुगच्छेमदेवाः पुत्रैर्भ्रातुभिर्दुवाहिरण्यैः नागम् गृह्णानाः सुगतश्च लोके प्रदीये पृष्ठे अधिलोचने दिवः आवाचो मध्यमरुहद्भुरण्यलयमज्ञसत्पदिष्टे गिदानः पृष्ठे पृथिव्यानि हि तोदविद्युदृढस्पदकृणतेये पृथन्यवः अयमज्ञर्वीरतमो वयोधाः सहस्तिजोधीप्यधामप्रयच्छन् विभ्राजमानः सलिलस्य मध्यमप्रयाति दिव्यानि धाम सम्रच्छबद्धमनसंप्रयाताज्ञे प्रसोदे वयानाम् कृणध्वम् अस्मिन् स्वस्थे अभ्युत्तरस्मिन् विश्वे देवा यजमानश्च चेतत एनासहस्रम् वहसि येनाज्ञे सर्ववेदसम् तेनैमञ्जज्ञम् नावहदे मयानायमुत्तमः उद्बध्यस्ताज्ञ प्रतिजायुष्येण विश्वामूर्ते सुगौश्रेयथामयम् च पुनः कृण्वर्ग्यस्तापितरय्यमानमन्वादागुंसे प्रयजन्तुमेतम् अयन्ते यो निर्वृत्ययो यतो जातो अरोचसाः सञ्जानम् न ज्ञानोहासानोवर्धयायम् स्तु वयम् त्वेन्धानास्तनवम् पुषेम
मह्यन्नवन्ताम् प्रतिषष्टदस्यस्त्वयाध्यक्षेण पदनायेन महदेवाविहवेशन्दुसर्व इन्द्रावन्ता मरुत्वा विष्णुरग्निः मन्तरिक्षमुरुगोमस्तुमह्यम् मातःपलकामे अस्मिन् मयि देवाद्रविणमायन्ताम् मय्याशीरस्तु मयि देवहूतिः ैव्याहोता रावणसन्दपूर्वेष्टा स्याम तनुवासुवीराः मह्यम् यजन्तमयानि हव्यागोजः सत्यामनसो मे अस्तु येनो मालिकाङ्गनमच्छनाहम् विश्वे देवासो अधिवोचता मे देवे ऋणक्रमाद विश्वे देवादयध्वम् आहास्महि प्रजया मादनोभिर्मारधामद्भिहृदय सोमलायन् अग्र्मण्यम् प्रतिघतम् पुरस्तादलब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु निगतः पुनस्ते वैषाणाम् चित्तम् प्रबुधा विनेशते धाताधातृनाम् भुवनः सयस्पतिर्देवगुंसवितारमभिमादिषाः इमम् यज्ञमश्विनो भा बृहस्पतिर्देवाः पाहाम् द्विजमानन्यर्थात् पुरुर्व्यजानो वृषः शर्मयगुंसदस्मिन्हवे पुरुहोतः पुरुक्षो प्रजाये हयस्वमृणयन्द्रमानोरीर्षोमापराधाः येन सपत्रापते भवन्त्यन्द्राग्निभ्यामवाधामहेतान् वसवो रुद्रादित्या उपरिस्पृशम् मोकञ्चत्वारमधिराजमकरन् अर्वाञ्चमिन्द्रमहतो हवामहेयो गोयुद्धनिजस्वरीद्यः इमन्नो यज्ञम् विगमेजुषस्वास्य कुर्म हरिवो मेदिनम् त्वा अग्नेर्मन्वे प्रथमस्य प्रचेतसोऽयम् पाञ्चजन्यम् बहवस्तमिन्धते विश्वस्याम् विषप्रविशिपागुंसमीमहे समामञ्जत्वगोहशः यस्येदम् प्राणन्यमिषद्यजे यस्य जातुञ्जनमानम् च केवलम् स्तौम् यज्ञन्नाथिजोजो हरीमि समामञ्जत्वगोहसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतसोऽर्थग्नस्तोमा उपमामुपागुः यो दासुरस्वकृतोहमुपगन्दासनामञ्जत्वगुंहसः यः सङ्ग्रामम् नयति संवशे युधेयः पुष्टानि सकम् सृजत्रयाणि स्तौमेन्द्रम् नाचितोजो हवेमि सनामञ्जत्वगुंहसः मन्वेभाम् मित्रावर्णातस्य वित्तगुम् सत्योजदातृगुंहनायञ्जुजेथे या राजानगुम् सरसञ्जातमुग्रादानामञ्जलमागतः यो भागुमृथरस्मिः सत्यधर्मामिषश्चरङ्गमभयाति दूषयन् सौमित्रावरुणानाथिजोजो हवेमि तौ नामञ्च समागतः भायोः स पितर्विदधानि मन्महे यावात्मन्वद्विभृतो योजरक्षरः यो विश्वस्य परिवोपभोगस्तौ नामञ्च समागतः उपशेष्ठानाशिरो देवयोर्धर्मे अस्थिरन् सौमिरायुन्दविदारन्नाथितोजो हवेमि तौ नामञ्जतमागतः कथीनामक्तबोधये सुभङ्गमिष्टौ सुगमेभिरश्वैः देवेश्वरिशिरमोजस्तौ नामञ्जतमागतः यदयालम् वहतगुम् सौर्यायाश्चरक्तेन संसदमिच्छमानौ सौमि देवावश्विनौ नाथितोजो हवेमि तौ नामञ्जतमागतः मरुताम् मन्वे अधिना ब्रुवन्तु प्रेमाम् वाचम् विश्वा भवन्तु विश्वे आशोनुभवे श्रीमानोदये तेनामुञ्चन्तेन सह यज्ञमायुधम् वेदजगम् सहस्रद्दिव्यगम् सर्धः प्रतनासु जिष्णो सौमि देवान् मरुतो नाथिलोजो हवीमि तेनामुञ्चन्तेन सह देवानाम् मन्वे अधिना ब्रुवन्तु प्रेमाम् वाचम् विश्वा भवन्तु विश्वे आशोनुभवे श्रीमानोदये तेनोमुञ्चन्तेन सह यदिदम् माभिषोचति पौरुषेयेण देव्येन स्तोमि विश्वान् देवान्नाथितोजो हवेमि तेनोमुञ्चन्तेन सह अनुनाद्यानुमदरम् विदनुमदे त्वम् वेष्मानरो नमोक्त्या पृष्ठो दिवि ये अप्रभेदाभिजभिरोजोभिर्ये प्रतिष्ठे अभवताम् वसूनाम् सौमिद्यावापृथिवेनाथितोजो हवेमि तेनोमुञ्चतमगुंहसः उर्वीरोदसे वरिवक्ष्णोदम् क्षेत्रस्य पत्नी अधिना ब्रूयातम् सौमिद्यावापृथिवेनाथितोजो हवेमि तेनोमुञ्चतमगुंहसः
यत्र वयम् पुरुषत्राय विष्ठा विद्वांसश्च कृमागच्छ नागः कृतेष्वस्माकम् मदितेन नागाव्येनाकम् सजस्रथो विश्वयज्ञे यथा हतद्वसवो गौर्यम् चित् प्रतिषिदामुञ्चदायत्राः ्रमञ्चाव्यगौहप्रातार्यज्ञे प्रतरान्नायुः चतुर्थकाण्डः समाप्तः।